अष्टावधे राम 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 श्री रामनाम संगीतम की जय. ஸ்ரீமத் பாகவதத்தில் 10வது ஸ்கந்தம் பூர்த்தி அடைஞ்சிட்டு இப்போ 11வது ஸ்கந்தம் பாராயணம் பண்ணோம். ஓம் நமோ பகவதே வாசுதேவாய. ஸ்ரீமத் பாகவத மகாபுராணம் ஏகாதಶ ஸ்கந்தः அது பிரதமோத்தியாய முதல் அத்தியாயம். 11வது ஸ்கந்தம் முதல் அத்தியாயம். ஸ்ரீ பாதராயணுருவாச்ச பிரத்வாத இत्यवदं कृष्णः सवरामो यदुभिर्वृतः भुव अवतार यत् भारं जविष्टं जनयन् कलिं ये गोविदः सुबहुपाण्डुसुधाः सपत्नैर्द्योत्यदहेरणं कच ग्रहणादिभिस्तान् कृत्वा निमित्तमितरे तरदः समेतान् हत्वा नृपान् निरहरत् श्रुतिभारमेषः भूभारराजं पृतना यदिभिर्नरास्त्य गुप्त हि स्वबाहुभिरचिन्तयत्तप्रमेयः मन्य अवनिर्ननु गद अप्यगदं हि भारं यत्यातवं कुलमहो अविशक्यमास्ते नैवान् यतः परिपव अस्य भवेत् कथञ्चित् मत्संशयस्य विभुवोन्नहडस्य नित्यम् अन्धकलिं यदुकुलस्य विधाय वेणुस्तम्भस्य पत्नीमिवः शान्तिमुपैदिष्दाम एवं जपसितो राजन् सत्यसङ्कल्प ईश्वरः सावव्याजेन विप्राणं संचक्रे स्वकुलं विभुः स्वमूर्त्या लोकलावण्यनिर्मुक्त्या लोचनं नृणां गीर्व्यस्तः स्मरतां चित्तं पदेस्तानीक्षतां क्रियाः आचित्यगेत् सुश्लोकं विदत्यः यञ्चसानुकौ तमो अणयः तरिष्यन्तीत्याघात् स्वं पदमीश्वरः. राजोवाच ब्रह्मण्याणं वदन् याणं नित्यः पुरत्वोपसेविनाम विप्रसापः कथमभूत् कृष्णीं वेष्णीनाम कृष्णचेतसां यन्निमित्तः स वै शापो यातृशो ध्वजसत्तमः कथम्यात्मनां वेद एतत् सर्वं वदस्व मे. शेषोवाच विप्रत्वभुः सकलसुन्दरसन्निवेशं कर्माचरन् भुवि सुमङ्गलाम् आप्तकामः आस्ताय धाम समरममाण उदारकीर्तिः समर्थकैच्छत कुलं स्थिरकृत्य शेषः कर्माणि पुण्यनिबहानि सुमङ्गलानि गायत् जगत् कलिमला अपहराणि कृत्वा कालात्मना निवसतः यदिदेव गेहे पिण्डारकं समगमन् मुनयो निसृष्टाः विश्वामित्रासितः कण्वो दुर्वास भृगुरङ्गिराः काश्यपः वामदेव अत्र वसिष्ठो नारदादयः गिरिडन्दस्तान् उपव्रज कुमारः यदुनन्तरः उपसङ्गृह्य पप्रचुर् अविनीता विनीतवत् देवविषयित्वा स्त्रीवेषैः साम्बं जाम्बपदीसुतं येषा पृच्छदिवो विप्रः अन्तर्वत्न्याभिषेक्षणा नष्टं विलज्जति साक्षात् प्रप्रोद अमोघदर्शनाः सुशोष्यन्ति पुत्रकामः किंचित् सञ्जनिष्यति एवं प्रलप्ता मुनयस्ताणूचुः कुपिता नृप जनयिष्यति वो मन्तः मुसलं कुलनाशनं तत्सत्पदे अदितं सन्त्रस्तः विमुच्यः सकसोदरं साम्बस्क्यं तस्मिन् मुसलं कल्वयस्मयं किं कृतं मन्दवाक्यैर्न किं वदिष्यन्ति नो जनाः. यदि विक्पलितः गेहान् आदाय मुसलं ययुः तच्चोपनीय सदसे परिम्लाणमुखर्षयः राक्षः आवेदयान् चक्रुः सर्वयादवसन्निधौ श्रुत्वामोघं विप्रसापं दृष्ट्वा च मुसलं नृपः विस्मितः वै सन्त्रस्तः बभूवुर्द्वारगोकसः तच्चूर्णयित्वा मुसलं यदुराजश्च आहुगः समुद्रसलिलं प्रास्यं लोहं चासावशेषितं कश्चिन् मत्स्यो अकसिल्लोहं चूर्णानि तरलिस्ततः उक्ष्यमाणानि वेलाणयं लक्ष्यानि आसने किलैरखाः मत्स्यो गृहीतो मत्स्यक्ष्णैर्जालिनान्यैः सहार्णवे दशोदरगदं दस्यो उदरगदं लोहं न शल्ये लब्धः अकरोत् भगवन्याद् सर्वार्थ ईश्वरावि तदन्यता कर्तुं नैच्छत् विप्रसापं कालुरूपी अन्वमोदत. इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादशस्कन्धे प्रथमोऽध्यायः. श्री हरि नमः श्री हरि नमः श्री हरि नमः. गोपिकार्जुनस्मरण गोविंद गोविंद. जय जानिकान्तस्मरण जय जय राम राम. आंजनेय स्वामी की जय. सकल साधुमणि की जय. अथ तृतीय अध्यायः. श्रीशुकोवाच गोविन्दपचगुप्तायं द्वारवत्यं गुरुत्वः अवाच्यन् नारद अभीक्ष्णं कृष्णो उवासन लालसः
होणुहराजन् इन्द्रियवान् मुकुन्दचरणाम्बुजमन्न भजेदः सर्वदो मृत्युम् उपास्यम् अमरोत्तमैः तमेकदा तु देवर्षि वसुदेवगृहागतम् अर्चितं सुखमासेनम् अभिवाद्येदमब्रवीत् वसुदेवोवाच भगवन् भवतु यात्रः स्वस्तिः सर्वदेहिनां क्रमणानां यदा पित्रोरुत्तमश्लोकवात्मनां बोधानां देवचरितं दुःखाय च सुखायैव हि साधनं तादृशाम् अच्युतात्मनां भजन्ति ये यदा देवान् देवा अवि तथैव तान् चायैव कर्मसज्जीवाः साधवः दीनवत्सलः ब्रह्मस्तथा विपुच्चामो धर्मान् बाहवतांस्तव या श्रुत्वः सत्या मत्यमुच्येत सर्वतोपयात् अहं किल पुराणन्तं प्रजात्वमुक्तिदम् अभूजयं न मोक्षयः मोहितो देवमायया यदा विचित्रव्यसनात् भवद्भिर्विश्वतो भयात् मुच्येम ह्यञ्जसैवात्ता तदा नशादिसुव्रत श्रीशुवाच सञ्चन्नेवं राजन्नेवं कृतप्रश्नो वसुदेवेन धीमदा वेदस्तमाह वदेवर्षि हरिः संस्मारितो गुणैः नारदवाच सम्यक् एतत् व्यवसितं भवतः सात्वतः यत्पृच्छसे बाहवदान् धर्मस्त्वं विश्वभावनान् श्रुतो आतृदो वा अनुमोदितः सत्यपुणादितद्धर्मो देवविश्वत्रुः अभिः हि तया परमकल्याणः पुण्यश्रवणकीर्तनः स्मारितो भगवानत्य देवनारायणो मम अत्राप्युताहरन्तीम् इमम् इतिहासं पुरातनम् आश्रबाणं च संवादं विदेहस्य महात्मनः प्रियव्रतनाम सुतो मनोः स्वायम्भुपस्त्ययः तस्याप्नित्रस्ततो नाभिर्ऋषभस्तत्सुतप्रस्मृतः तमाहुर्वासुदेवांसं मोक्षधर्मविवक्षयाम् अवतीर्णं सुतशतं तस्यासित् ब्रह्मभारकं देशं वै भरतो ज्येष्ठनारायणपरायणः विख्यातवर्षमेतत् यन्नाम्नः भारतम् अद्भुतं स भुक्तवोहं त्यक्तेमां निर्गतस्तरस्तपसः हरिम् उपासिनस्तत्पतिभिं लेभे वैः जन्मविस्त्रिभिः तेषां नवप्त्युपपदयो अस्यः समन्ततः कर्मतन्त्रप्रणेदार एकाशितित्वचार्यः नवापवन् महाबाहमुनयोः ख्यातशंसिनः श्रमणः वादरशुन आत्मविद्याविशारदाः कविर्हरिरन्तरिक्ष प्रबुद्धः पिप्पलायनः आविर्होत्रत्रिमिणश्चमसः करभाजनः ते भगवद्रूपं विश्वं सदात्मकम् आत्मना अव्यतिरेकिनः पश्यन्त व्यसनमहिम् अव्यहदेष्टकतयः सुसिद्धं सात्य गन्धर्व यक्ष नरकिन्नर नागलोकान् मुक्ता चरन्ति मुनिचारणबोधनाद विद्याधरत्वचकवां भुवनानि कामं दये गदानिभिः सत्रमुपजग्मुर्यदुर्चया वेदायमानं ऋषिभिर अजन अभि महात्मनः तान् दृष्ट्वा स्वजसङ्कासान् महाबाहवदान् नृपः यजमान अग्नयो विप्रः सर्वे यवोपदस्तिरे विदेहस्तान् अभिप्रत्यः नारायणपरायणान् वेदः सम्भोजयन् चक्रे आसनस्तान् यथार्हतः तान् रोचमानान् स्वरुचः ब्रह्मपुत्रोपमान् नव पप्रच्च परमप्रीतः प्रश्रया वणदो नृपः इति उवाच मन्ये भगवतः साक्षात् पार्षदानुभवमदत्वशः विष्णुर्बोधानि लोकानां पावनाय चरन्ति हि दुर्लभो मानुषो देहो देहिनं क्षणभङ्गुरः तत्रापि दुर्लभं मन्ये वैकुण्ठप्रियदर्शनम् अदा आत्यन्तिकं क्षेमं पृच्छामो भवतो अनघः संसारे अस्मिन् क्षणात् अवे सत्सङ्गसेवतिर्नृणां धर्मान् बाहवदान् रोधः यदिनः श्रुतये श्रमं ये प्रसन्नः प्रपन्नाय दास्यत्यात्मानम् अभ्यजः श्रीनारदवाच एवं ते निमिना पृष्ठ वसुदेव महत्तमः तदिपूज्य अप्रपन्न प्रत्यः सतस्यत्विजं नृपं कविरुवाच मन्या कुतश्चित् भयमच्युतस्य पादं भुजो उपासनमत्र नित्यम् उद्विग्नबुद्धिरसदात्मभावात् विश्वात्मनः यत्र निवर्तते बिः ये वै भगवदा प्रोक्त उपाय ह्यात्मलप्तये अंजपुंसाम् अविदुषां वित्ति भागवतान् हि दान् यानास्ताय नरो राजन न प्रमात्येत कर्षचित् दावण निमिल्यवान् यत्र न स्खलेन पदे दिह कायेन वाचा मनसेन्द्रियर्वाह बुद्ध्यात्मना वा अनुसृता स्वभावात् करोति यत् सकलं परस्मै नारायणाय यदि समर्पयेत् तत् वयं तृतीया अभिनिवेशतः स्यात् ईशा तवेदस्य विपर्ययो स्मृतिः तन्माय यादो बुधः आपचेत्तम भक्तैः एषम गुरुदेवतात्मा अविद्यमानो अव्याववादी हि त्वयोर्त्यादुदयः स्वप्नमनोरथौ यदा
तत्कर्म संकल्प विकल्पकं मनोः बुधः निरुन्त्यात्यपयं ततः स्यात् शृण्वन् सुभद्राणि रथाङ्गपाणिर्जन्मानि कर्माणि च यानि लोके गीतानि नामानि तदर्थकानि गायन् विरज्यो विचलित असङ्गः एवं रथः स्वप्रियनामकीर्त्यः जातानुरागो हृदचित्त उच्चैः असत्यदोरोदिति रौतिका यदि उन्मादवन् नृत्यति लोकबाह्यः कं वायुमग्निं सरलं महिं च ज्योतिंषि सत्त्वानि दिशोत्रमादीन् सरित्समत्रां च हरिः शरीरं यत्किञ्चः बोधं प्रणमेतानन्यः भक्तिपरेशानुभव विरक्तिरन्यत्र चैवश स्त्रीकायककालः प्रवर्त्यमाणस्य यदाश्नत स्युः दृष्टिपुष्टिः श्रुतवायु अणुकासम् इत्योच्युताङ्क्रिं भजतो अणुवृत्त्यः भक्तिर्विरक्तिर्भगवत् प्रबोधः भवन्ति वै भागवतस्य रजंस्ततः परमशान्तिमुपैति साक्षात् राजोवाच आदभागवतं ब्रूत यद्धर्मो यातृशो नृणां यदाचरति यत्प्रोधे यैर्लिङ्गैर्भगवत्प्रियः हरिर्वाच सर्वबोधेषु यः पश्यत् भगवद्भावमात्मनः बोधानि भगवत्यात्मन्येष भगवद्बाहुदत्तमः ईश्वरेषु तदीनेषु बालिशेषु त्रिषु च प्रेम मैत्री कृपोपेक्षा यः करोति स मध्यमः अच्छायां च हरये भोजां यः शतये हृदये न तद्भक्तेषु चान्येषु स भक्तः प्राकृतस्मृतः गृहात् अभीन्द्रियैरर्थान् यो न द्वेष्टिर्न हृष्यति विष्णुर्मायामिदं पश्यन् स वै बाहुदत्तमः देहेन्द्रियप्राणमनोधियं योः जन्माप्ययुक्षुत् वयदर्शनकृच्छः संसारधर्मै अभिमुह्यमानः स्मृत्यः हरिर्भागवतप्रधानः न कामकर्म बीजानं यस्य चेतसि सम्भवः वासुदेवैकनिलयः स वै बाहुदत्तमः न यस्य जन्मकर्मप्यं न वर्णाश्रमजादिभिः सज्जते अस्मिन् अहम्भावो देहे वैसव हरिप्रियः न यस्य स्वः पर इति वित्तेष्वात्मनि वा विदाहं सर्वबोधसमशान्तः स वै बाहुदत्तमः त्रिभुवनविभवहेदवे अप्यहुण्डस्मृतिर् अजितात्मसुरादिभिर्विमृक्यात् न चलति भगवत्पदारविन्द लवनिमिष अर्थमपि य सव वैष्णवाक्रियः भगवदवरु विक्रमाङ्गुलिशाखा नखमणिश्चन्द्रिकया निरस्तताभे हृदि कथमुपसीदतां पुनः स प्रभवति चन्द्रयुवोदिते अर्कतापः व्यसुजति हृदयं न तस्य साक्षात् हरिरवसाभिहितो अप्यहोगनाशः प्रणयरशणयः तदाङ्गिर्पद्मः स भवति भागवतप्रधानमुक्तः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे तृतीयोऽध्यायः श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिकार्जुनस्मरण गोविंद गोविंद जय जानिकान्तस्मरण जय जय राम राम आंजनेय स्वामी की जय। अथ तृतीयोऽध्यायः राजोवाच परस्य विष्णुर्यशस्य मायनामपि मोहिनीं मायां वेदमिच्छामो भगवन्तो प्रवन्तनः नाणतृप्ये जशन् युष्मत्वचोः हरिकथामृतं संसारतापनिरस्तप्तो मध्यस्तत्तापमेषचं मे अन्तरिक्षोवाच येभिर्भूतानि भूतात्मा महाभूतिर्महापुरुषः ससज्जोच्चावचान् आद्य स्वमात्रात्मप्रसिद्धये एवं सृष्टानि भूतानि प्रविष्टः पञ्चतादिभिः एकदः दशता आत्मानं विभजन्त्युषते गुणान् सपुञ्चाणः आत्मप्रत्योदितैः प्रभुः मन्यमाण इदं सृष्टम् आत्मानमिह सज्जते कर्माणि कर्मभिः कुर्वन् सन्निमित्तानि देहवृत् तत्तत् कर्मफलं गृह्णन् ब्रह्मदीह सुखेतरम् इत्थं कर्म गतिर्गच्छन् बह्वपत्रवः पुमान् आबोधसम्प्लवात् सर्गं प्रलयावस्नदे अवशः धातु उपप्लव आसन्ने व्यक्तं द्रव्यगुणात्मकम् अनदिनतरः कालः ह्यव्यक्तया अपकर्षति सदवशः ह्यनावृष्टिर्भविष्यत् उल्पणा भुवि तत्कालो उभुच्छितोष्णर्कौ लोकां स्त्रीण प्रदभिष्यति पादालतलमारभ्यः सङ्घर्षणमुखानलः दहन् उत्पसिको वेश्वक्य वर्तते वायुनेतितः सांवर्तको मेघगणो वर्षति स्म सदं समाः दाराभिर्हस्तिहस्ताभिर्लीयते सलिले विराट् ततो विराजमुत्सर्जः वैराजपुरुषो नृपः अव्यक्तं विशते सूक्ष्मं निरिन्तन इवानलः वायन हृदगन्ताभुः सरलत्वाय कल्पते सरलं तद्रसं ज्योतिष्वायुः कल्पते हृदरूपं तु तमसा वायुज्योतिः प्रलीयते यदा स्पर्शः अवकाशेन वायुर्नभसि लीयते कालात्मनः हृदगुणनभ आत्मनि लीयते इन्द्रियाणि मनोबुद्धिः सह
वैकारिकै नृप प्रविशन्ति अहङ्कारं स्वगुणैरहमात्मनि येषा माया भगवतः सर्गस्थित्यन्तकारिणी त्रिवर्णिवर्णिदास्तां त्रिवर्णवर्णिदास्माभिः किं भूय शोधमिच्छसि राजोवाच यदेदमैश्वर्यं मायं दुस्तरम् अकृतात्मभिः तरन्त्यञ्च स्थूलधियः महर्षि इदमुच्यतां प्रबुद्ध उवाच कर्मणार्वमाणानां दुःखहत्यै सुखाय च पश्यत् पाकविपर्यासं वेदनिचारिणां नृणां नित्यातिथेन प्रीत्यन् दुर्लभेन आत्ममृत्युना भापत्याप्तपशुभिः काप्रीतिः साधितैश्चलैः एवं लोकं परं विद्यन्नस्परं कर्म निर्मितं सदुल्या अतिशयत्वंसं यदा मण्डलवर्तिनां तस्मात् कुरुं प्रपद्येतः जिज्ञा सोषय उत्तमं साब्दे परे च जष्णादं ब्रह्मण्युपसमाश्रयं तत्र बाहवदान् धर्मान् शिक्षयत् कुर्म आत्मदैवतः अमायया अणुप्रत्यः यस्दुष्येत् आत्मा आत्मदो हरिः सर्वदा मनसा असङ्गमादो सङ्गं च साधुषु तयं मैत्रीं प्रश्रयं च बोधे श्रद्धः यथोचितं शौचं तपस्तितिक्षां च मौनं स्वाध्यायमार्जवं ब्रह्मचर्यम् अहिंसा च समत्वं तन्तसंशयोः सर्वत्र आत्मेश्वरान् भिक्षां कैवल्या अणिकेतलां विविक्तचेरवसनं सन्तोषं येन केनचित् श्रद्धा बाहुवते शास्त्रे अनिन्तम् अन्यत्र चाभिः मनोवाक्कर्मदण्डं च सत्यं समतमाभवि श्रवणं कीर्तनं ध्यानं हरिरद्भुतकर्मणः जन्मकर्मगुणानं च तदर्थः अखिलचेष्टितम् इष्टं दत्तं तपो जप्तं नृत्तं यश्चात्मनः प्रियम् दारान् सदान् गृहान् प्राणान् यत्परस्मै निवेदनं यत् कृष्णात्मनादेषु मनुष्यस्य च सौहृदं परिचर्यां चौपयत्र महसु साधुषु परस्परानुकथनं पावनं भगवत्यशः मिदोः रतिर्मितस्तुष्टिर्निवृत्तिर्मिद आत्मनः स्मरन्तः स्मारयन्तश्च मिदो अहोकहरं हरिं भक्त्या सञ्जातीय भक्त्या बिप्रत्युत्पलकां धनं क्वचित् रुदन्ति अच्युत चिन्तया क्वचित् असदितान्तन्ति वदन्त्यलौकिकाः नृत्यन्ति गायन्ति अनुशीलयन्त्यजं भवन्ति दृष्टिं परमेत्य निर्वृतः इति भागवतान् धर्मं शिक्षण भक्त्या तदुत्तया नारायणपरो मायाम् अञ्चस्तरदि दुस्तरां राजवाच नारायणम् अभिधानस्य ब्रह्मणः परमात्मनः निष्ठाम् अर्हत न वोढव्ययं हि ब्रह्मवित्तमः पिपुलायन उवाच स्थित्यद्भव प्रलयहेतु अहेतुरस्य यत्स्वप्नजागरसुषुप्तिषु सद्बहिश्च देहेन्द्रियासु हृदयानि चरन्ति येन सञ्जीवितानि तदवेहि परं नरेन्द्र नैदन्मनो विशदिकागुत चक्षुरात्मा प्राणिन्द्रियाणि च यदानलम् अर्चिष स्वाहा शब्दभिः बोधक निषेधदया आत्ममूलम् अर्थोक्तमाहं यतृते न निषेधसिद्धिः सत्त्वं रजस्तमेति त्रिवृत् एकमादौ सूत्रं महानहमिति प्रवदन्ति जीवं ज्ञानक्रियात्वबलरूपं तयोर्शक्ति ब्रह्मैवभाति सदसश्च तयो परं यत् नात्मा चचान न मरिष्यति नैतते असौ न क्षीयते सवणवित् व्यभिचारिणं हि सर्वत्र शश्वत अणवाय उपलब्धिमात्रं प्राणो यतेन्द्रियं बलेन विकल्पितं सत् अण्डेषु पेशिषु तरुषु अणिविशिष्यदेषु प्राणो हि जेपमुपदापति तत्र सन्ने यतीन्द्रियगणे अहमि च प्रसुप्ते कूटस्थ आसि मृदे तदनुस्मृतिर्नः यदि अब्जनाभचरणैषणयो उरुभक्त्या चेदो मलानि विदमेत् गुणकर्मचानि तस्मिन् विशुद्ध उपलभ्यत आत्मतत्त्वं साक्षात् यदामलदृशो सवितृप्रकाशः राजवास कर्मयोगमदः न पुरुषो येन संस्कृतः विधीयेहासु कर्माणि नैष्कर्म्यं विद्यते परम् एवं प्रश्नं ऋषिन् पूर्वम् अपृच्छं पितरन्तिके न प्रमण्णं ब्रह्मणः पुत्रस्तत्र कारणमुच्यताम् आविर्होत्र उवाच कर्म विकर्मेति वेदवादनलौकिकः वेदस्य च ईश्वरात्मत्वात् तत्र मुह्यन्ति सूरयः परोक्षवादो वेदो अयं बालानाम् अनुशासनं कर्ममोक्षाय कर्माणि विदत्ते ह्यकथं ह्यदा नाचरति यस्तु वेदोक्तम् स्वयमग्निः जितेन्द्रियः विकर्मणा ह्यधर्मेण मृत्युर्मृत्युम् उपैति सः वेदोक्तमेव कुर्वाणि नित्यं अर्पितम् ईश्वरं नैष्कर्म्यं लभते सिद्धिं रोचनात्ता फलश्रुतिः य आशु हृदयकन्दिमिनिर्जहिषु परात्मनः विद्नोपचरेत् देवं तन्त्रोक्तेन च यकेशवं
लब्धानुग्रह आचार्याद्देनः सन्दर्शितागमः महापुरुषम् अभ्यर्चन् मूर्त्याभिमतया आत्मनः शुचिः सम्मुखम् आसीनः प्राणसंयमनादिभिः पिण्डं विशत्य संन्यासं तद्रक्षो अच्छेतरेण आच्छाद हृदयचाभिः यथा लब्धोपचारकैः द्रव्याश्रित्यात्मलिङ्गाभिः निष्पाद्य प्रोक्ष्य आचासनम् पात्यादीन् अवकल्प्यातः सन्निधाप्य समाहितः हृदादिभिः तदन्यासो मूलमन्त्रेण चार्चयेत् साङ्गोपाङ्गं सभाषदां तां तं मूर्तिम् स्ममन्त्रतः पात्यार्क्य आचमनीयात्यैः स्नानवासो विभूषणैः गन्धमाल्याक्षतस्रग्भिर्धूपदीपोपहारकैः साङ्गं सम्पूज्य विधिवत् स्तवैः स्तुत्वा नमेत् हरिम् आत्मानं तन्मयं ध्यायन् मूर्तिं सम्पूजयेत् हरेः शेषमादाय शरसिः स्वादान्य उद्वास्य सत्कृतम् एवम् आज्ञार्कदो यादौ अदितौ हृदये च यः यजिस्वरम् आत्मानम् अचिरान् मुच्यते हि सः यजिस्वरम् आत्मानम् अचिरात् मुच्यते हि सः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे तृतीयोऽध्यायः। श्री हरे नमः श्री हरे नमः श्री हरे नमः। गोपिका जीवनस्मरण गोविंद गोविंद। जय जानकांत स्वामी जय जय राम राम। आंजनेय स्वामी की जय। अथ चतुर्थाध्यायः। राजोवाच यानि यानि हि कर्माणि यैः स्वच्छन्तजन्मभिः जगे करोति कर्ता न वा हरिस्तानि ब्रुवन्तनः। त्रिमिल उवाच य वा अनन्तस्य गुणान् अनन्तानुक्रमेष्यन् सद्हो बालबुद्धिः रजांसि भूमिर्गणयन् कथञ्चित् कालेनः नैवाखिल शक्तिदाम्नः बोधयतां पञ्चविध आत्मसृष्टैः पुरं राजं विरचय्य तस्मिन् स्वांशिनः विष्टः पुरुषापितानम् अवाप नारायणम् आदिदेवः यत्काय यशः भवनत्रयस्तन्निवेश यस्येन्द्रियस्तन्तनुप्रदाम् उभयेन्द्रियाणि ज्ञानस्वतः स्वसनतः लब्ध बलमोजयीहः सद्वादिभिः तिथिलयोद्भव आदिकर्ताः। आदवबुच्चतुर्थे रजसांस्य सर्गः विष्णुस्थितः कृतपतिर्प्रजधर्मसेतुः रुद्रः अप्ययाय तमसा पुरुषस्य आद्यः विद्युद्भवस्थितिलया सततं प्रजासु धर्मस्य दक्षदुहितर्यजनिष्ठमूर्त्यां नारायणो नरऋषि प्रबर प्रशान्तः नैष्कर्म्यलक्षणम् उवाच चचार कर्म दे यो अद्यापि चास्त ऋषिवर्य निषेविताङ्घ्रिः इन्द्रो विशङ्क्य ममदाम निःसृषतीति कामन्ययुङ्क्त सगणं स पदव्युवाक्यं गात्वाप्सरो गणवसन्तसुमन्तपादिः श्रीप्रेक्षणो शिबिर् अविद्यतन्महिमहिज्ञः विज्ञाय चक्रकृतमक्रमम् आदिदेवः प्राह प्रहस्य गातविस्मय येजमानान् मा वैष्णवो मदनमारतदेवपत्वः गृह्णीत न बलिमशून्यमिमं कुरुत्वम् एतं प्रवृत्य अभयदे नरदेवदेवः सर्वेण नम्रशिरसः सगृणं तमूचुः नैतद्विभो त्वयि परे अविकृते विचित्रं स्वरामधीर निघरादपादपद्मे त्वां सेवपदां सरकृता बहवो अन्तरायः स्वौघं विलङ्क्य परमं व्रजतं पदं ते नान्यस्य पश्यसि फलिन् तदतः स्वभागान् तत्ते पदं त्वम् अविदा यदि विघ्नमूर्तिमुत्नि श्रुतित्रिकालं गुणमारद दैह्व्य शैष्ण्यान् अस्मोणपाल जलदि अदितेज्य केचित् क्रोधस्य यान्ति प्रबलस्य वशं पदे गोर्मज्जन्ते दुश्चरतपश्च कृतोत्सृजन्ति इति प्रणतां देशां स्त्रियोः आद्यत्पददर्शनः दर्शयामास शुश्रूषाम स्वच्छतः कुर्वतीर्विभुः दे देवानुचरः दृष्टः श्रियः श्रीरिव रूपिणी गन्तेन मुमुहुस्तासां रूपौदार्य हतश्रियः तानाह देवदेवेश प्रणदान प्रसन्निव आसां एकतमां भृङ्क्त्वं सवर्णं स्वर्गभूषणम् ओमित्यादेशम् आदायः नत्वा तं स्वरवन्तिनः ऊर्वशीम् अप्सरश्रेष्ठं पुरस्कृत्य दिवं जयुः इन्द्रायाणं ये सदसि शृण्वतां त्रिदिवौगसाम् ओच नारायणबलं शक्रस्तत्र स विस्मितः अंशस्वरूप्य अवदत्यच्युत आत्मयोगं तत्तु कुमारऋषभ भगवान् पिता नः विष्णुः शिवाय जगतं कलया विदीर्णस्तेनाहृदा मदिपिता श्रुतयो हयास्ये गुप्तप्यये मणुर् औषधि यश्च मात्स्ये ग्रौडे हदोः तिथि च उत्तरदाम्बस उत्तरदाम्बस क्ष्मां गौर्मिः कृतो
अत्र अमुदर्मथने स्वपृष्ठे ग्राहान्ते प्रबन्नम् इबराजम् उर्वराजम् अमुञ्चदात्तं संस्तन्वदाधिपतितान् श्रमणान् ऋषिंश्च सक्तं च वृत्रवदस्तमसि प्रविष्टं देवस्त्रियो असुरगृहे विहिता अनाथा जज्ञा सुरेन्द्रम् अभयाय सदां ऋषिं मे देवासुरे इति वै विदिश दैत्यपदिन सुरात्ते आत्मान्तरेषु भुवनान् यदतात् कलाभिः भूत्पादवामन इमाम् अहरत् बले स्मृष्मां याचञ्चलेन समदात् अदितेः सुतेभ्यः निःक्षत्रियाम् अकृत यां च त्रिशब्दकृत्वः रामस्तहैह्य कुलाप्यय भार्गवाग्निः स्वाप्तिं भवन्तः दशवक्त्रमहन्न सलङ्कं सीतापतिर्जयति लोकमलग्नकीर्तेः सीतापतिर्जयति लोकमलग्नकीर्तेः सीतापतिर्जयति लोकमलग्नकीर्तिः सीतापतिर्जयति लोकमलग्नकीर्तिः निःक्षत्रियाम् अकृत गां च त्रिशब्दकृत्वः रामस्तहैह्य कुलाप्यय भार्गवाग्निः स्वाप्तिं भवन्तः दशवक्त्रमहन्न सलङ्कं सीतापतिर्जयति लोकमलग्नकीर्तिः स्वाप्तिं भवन्तः दशवक्त्रमहन्न सलङ्कं सीतापतिर्जयति लोकमलग्नकीर्तिः भूमेर्बरावतरणाय यदुष्वजन्म जात करिष्यति सुरैरपि दुष्कराणि वादिर्विमोहयति त्यक्तहृद अददर्हान् श्रोत्रान् कलोवति भुजो न्यहनिष्यतन्ते एवं विधानि कर्माणि जन्मानि च जगत्पतेः पूर्णि भूरि यशसो वर्णितानि महाभुज इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे चतुर्थाध्यायः। श्री नमः श्री नमः श्री नमः। गोपिका जीवनस्मरण गोविन्द गोविन्द जय जानिकान्तस्मरण जय जय राम राम। अथ पञ्चमोऽध्यायः। राजोवाच भगवन्तं हरिं प्रायो न भजन्तात्मवित्तमः देशम् अशान्तकामाणां का निष्ठा अभिजितात्मनां। चमसुवाच मुखबाहुरुपादिभ्यः पुरुषस्य आश्रमैः सह चत्वारजग्निरे वष्णः वनैर्विप्रातयः पृथक् ये येषां पुरुषं साक्षात् आत्मप्रभुवम् ईश्वरं न भजन्त अवजानन्ति स्नानात् प्रष्टा प्रदन्त्यतः दूरे हरिकथा केचित् दूरे चाच्युतकीर्तनः श्रियसूत्रादयश्चैव दे अनुकम्जा भवातृषां विप्र राजन्यवैश्यो च हरिः प्राप्त पदान्तिकं सौदेनः जन्मनादापि मुह्यन्ताम्नाय वादिनः कर्मणोः विदः सप्ता मूर्खः पण्डितमानः वदन्ति चाडुगान् मूढः यया मात्या निगरोत्सुकाः ललसा घोरसङ्कल्पः कामः अहिमन्यवः ताम्बिकामानः पावः विहदन्ति अच्युतप्रियान् वदन्ति ते अन्योन्यम् उपासितस्त्रयोः गृहेषु मैथुन्यपरेषु चाशिषः एजञ्च शुष्टान् अभिधान् अदक्षिणम वृत्यै परम कृन्ति यद् पशून् अधस्तुतः श्रिया विभूत्याभिजनेन विद्ययः त्यागेन रूपेण परेण कर्मणः जातस्मयोन् अन्ततीयः सहेश्वरान् सदो अवमन्यन्ति हरिप्रियान् कलः सर्वेषु सस्वत् तनुप्लुत् स्वावस्थितं यदा खमात्मानम् अभीष्टमीश्वरं वेदोपगीतं शनः शृण्वते अबुधः मनोरथनं प्रवदन्ति वार्तया लोके व्यपायामिषम् अत्यसेवया नित्यस्तु जन्तुर्न हि तत्र ते स्तोतनः व्यवस्थितस्तेषु विवाहयज्ञे सुराग्रहीरासु निवृत्तिहृष्टा धनं च धर्मैकबलं यदो वै ज्ञानं सविज्ञानम् अनुप्रशान्ति गृहेषु युज्यन्ति कले वरस्य मृत्युं न पश्यन्ति दुरन्तवीर्यं यत् घ्राणपक्षः विहितः सुरायास्तदा पशोरालपनं न हिंसा एवं व्यवाय प्रजया न सदृत्या इमं विशुद्धं न विदुः स्वधर्मं ये तेनवं विदो असन्तः स्तप्तः सदभिमानिनः पशून् दृह्यन्ते विश्रप्तः प्रेत्यगादन्ति ते च तान् द्विषन्तः परकायेषु स्वात्मानं हरिमीश्वरं मृदगे साणपन्ति अस्मिन् बद्धस्नेह वदन्त्यतः ये कैवल्यम् असम्प्राप्तः ये चादिताश्च मूढतां त्रैवर्तिका ख्यते अक्षिणः आत्मानं घातयन्ति ते येदः आत्महनो अशान्ता अज्ञानि ज्ञानमानिनः सीदन्ति अकृतकृत्या वै कालत्वस्तमनोरथः हित्वात्यायासरच्चित्ता गृहापत्यसुहृश्रियः तमो विशन्ति अनिच्छतः वासुदेव परामुखाः। राजवाच कस्मिन् काले च भगवान् किं वर्णकीदृशो द्रुभिः नाम्ना वाक्येन विधि न भोज्यते तथोच्यतां। करवाचनुवाच कृतं त्रेतत् पापरं च कलिरित्येष केशवः नानावर्णाभिताकारो नानैव विधिनेच्यते
हृदय शुक्ल चतुर्बाहुर्जडिलः बल्गलाम्बरः कृष्णार्जुनो उपवीताक्षन् बिभ्रत् दण्डकमण्डलो मनुष्यास्तः तदा सन्तः निर्वैरः सुहृदसमः यजन्ति तपसा देवं समेन च तमेन च हंसः सुपर्णः वैकुण्ठो धर्मः योगेश्वरो अमलः ईश्वरपुरुषः व्यक्तः परमात्मेति ये त्रयदायं रक्तवर्णासव चतुर्बाहुस्त्रिमैकलः हिरण्यकेशस्त्रयात्मः शुक्लशुभाच्युपलक्षणः तं ततः मनुजा देवं सर्वदेवमयं हरिम् यजन्ति विद्यया त्रयः धर्मिष्ठः ब्रह्मवादिनः विष्णुरक्तः प्रश्निकल्पः सर्वदेव उरुक्रमः ऋषाकविर्जयन्तश्च उरुकाय इदिर्यते द्वापरे भगवन्श्यामः पीतवासः निजायुधः श्रीवत्सादिभिरङ्गैश्चः लक्षणैरुपलक्षितः तं तथा पुरुषं लभन्त्य महाराजोपलक्षणं यजन्ति वेदतन्त्राप्यम परं जिज्ञासवो नृपः नमस्ते वासुदेवाय नमः सङ्कर्षणाय च प्रत्युम्नाय अनिरुद्धाय नित्यं भगवते नमः नारायणाय ऋषिये पुरुषाय महात्मने विश्वेश्वराय विश्वाय सर्वभूतात्मने नमः इति द्वापरभूर्विश्व स्तुवन्ते जगतीश्वरं नानातन्त्रविधानेन कलापि यदा शृणु कृष्णवर्णं त्रिषा कृष्णं साङ्गोपाकास्त्रपार्षदं यज्ञैः सङ्कीर्तनप्राय यजन्ति हि सुमेधसः कृष्णवर्णं त्रिषा कृष्णं साङ्गोपाङ्गास्त्रपार्षदं यज्ञैः सङ्कीर्तनप्राय यजन्ति हि सुमेधसः कृष्णवर्णं त्रिषा कृष्णं साङ्गोपाङ्गास्त्रपार्षदं यज्ञैः सङ्कीर्तनप्राय यजन्ति हि सुमेधसः राम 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 ध्येयं सदा परिभवक्तम् अभीष्टदोषं स्थितास्पदं सेपविरिञ्चिनुतं शरण्यं नृत्यार्तिकं प्रणतपाप्तिबोधं वन्ते महापुरुषते चरणारविन्दं त्यक्त्वा सुतश्च च सुरेप्सितराज्यलक्ष्मीं धर्मिष्ठ आर्यवचसा यतः तारण्यं मायामृगं तैतमेप्सितम् अन्वदावत् वन्ते महापुरुषते चरणारविन्दं त्यक्त्वा सुतश्च च सुरेप्सितं राज्यलक्ष्मीं धर्मिष्ठ आर्यवचसा यतः तारण्यं मायामृगं दैतयेप्सितम् अन्वदावत् वन्ते महापुरुषते चरणारविन्दम् एवं युगानुरूपाप्त्यं भगवान् युगपत्तिभिः मणिजर्यश्च युज्यते राजन् श्रेयसाम् ईश्वरो हरिः कलिं सभाजयन्त्याद्यः गुणज्ञ सारभागिनः यत्र सङ्कीर्तनेनैव सर्वः स्वार्थ अभिलप्यते न ह्यत परमो लाभदेहिनं प्राप्यतामिह यतो विन्त्येत परमं शान्तिं नश्यति संस्कृतिः यदादिषु प्रजाराजन् कलाविच्छन्ति सम्भवं खलु खलुः भविष्यन्ति नारायणपरायणः क्वचित् क्वचिन् महाराज द्रविडेषु च भूरिशः ताम्रवर्णी नदी यत्र कृतमालपयस्विनी कावेरीच्च महापुण्य प्रदेशिच्च महानिधि ये पिबन्ति जलं दास मणिजेश्वर प्रायो भक्तः भगवतिः वासुदेव अमलाशयः देवर्षिभूत आप्तनृणां पितॄणां न किङ्करो नायमृणी च राजन् देवर्षिभूताप्तनृणां पितॄणां न किङ्करो नायमृणी च राजन् सर्वात्मना य शरणं गदो मुखन्तं परिहृत्य कर्तं स्वपादमूलभजतः प्रियस्य त्यक्तान्यभावस्य हरिः प्रदेशः विकर्म पश्चात् पतितं खादञ्चित्त तृणोति सर्वं हृदि सन्निविष्टः नारदवाच धर्मान् बाह्वतानित्यं श्रुत्पादः मिथिलेश्वरः ध्यायन्ते यान मुनेन प्रीतः स्व उपाध्यायो अभोचयन्ते तदन्तर्तदिरे सत्तः सर्वलोकस्य पश्यतः राजा धर्मान् उपदिष्टन् अव परमां गतिं तमाप्येतान् महाबाह धर्मान् बाह्वतां सुधान् आस्थितः सत्ययुक्तः नित्सङ्गः यास्यसे परम यवयो कलह तम्बोच्योर्यशसा बोर्धं जगत् बोद्धताम् अहमत् यत्वां बाहवान् ईश्वरो हरिः दर्शनालिङ्गनालाभैः शयनासनभोजनः आत्मा वां पाविदः कृष्णबुद्धस्नेहं प्रकृतोः वैरणयम द्रुपदयः शिशुपालो बौण्ड्र साल्वादयो गदिविलास विलोकनाद्यैः ध्यायन्त आहृदीय शयनासनादौ तत्साम्यमावुर् अणुरक्तदियां पुनः किं मावत्यबुद्धिमकृतः कृष्णे सर्वात्मनीश्वरे माया मनुष्यभाविनः गूढैश्वर्य पर्यव्यये भूभारासुरराजन्य हन्तभिः गुप्तये सदाम् अवतीर्णस्य निवृत्तिः यशो लोके विदन्यते शिशुवाच एतत्सत्ता महाबाहो वसुदेव अधिविस्मृतः देवकीच्च महाबाह जहुदुर्मोहमात्मनः इदिकासमिमं पुण्यं हदारयति यः समाहितः स विदुयेः समलं ब्रह्मभूयाय कल्पते इति श्रीमद्भागवते महापुराणे पारमहंस संहितायाम् एकादशस्कन्धे पञ्चमोऽध्यायः। श्री हरि नमः, श्री हरि नमः, श्री हरि नमः। गोपिकार्जुनस्मरणं गोविन्द गोविन्द। अथ षष्ठो अध्यायः। श्रीशुकोवाच अथ ब्रह्म आत्मजय देवैः प्रजैष अवृतो अप्यगात्
भवश्च बोधभव्येषु ययोः बोधगणैर्कृतः इन्द्रमरुद्भिर्भगवान् आदित्य असव अश्विनव तपो अङ्गिरसः रुद्रा विष्णुः सात्यश्च चेद्देवताः कन्द्रवात्सरसो नागः सिद्धचारणगुह्यकः ऋषयः पितरश्चैव सवित्यातरकिन्नरः द्वारकामुपसंजग्मुः संजग्मुः सर्वे कृष्णतिदृक्षवः अभुषा येन भगवान् नरलोकमनोरमः यशो विदेन योगेषु सर्वलोकमलाभहं दस्यं विप्राजमाननायां समृत्ताय महत्तिभिः यशक्षदा अवितृप्ताक्षः कृष्णम् अद्भुतदर्शनं स्वर्गोत्त्यनुपकरि माल्यश्चादिगन्तो यदुत्तमं दीर्घक्षत्रपदाभिस्तुष्टुर्जगदीश्वरं देववचः तदास्मदेनाद पदारविन्तं वृत्तिन्द्रियप्राणमनोवचोभिः यच्चिन्तयते आन्ध्रहृदि पापयुक्तिर्मुमुक्षुभिः कर्ममयोर्पाशात् अमाया त्रिकोणयः आत्मनिर्विभाव्यं व्यक्तं सजस्यावशिलुम्बसि तत्कोणस्थः नैदैर्भवानजित कर्मभिरज्यते वैः यस्वः सुखैः आभ्यभीदे अविरदो अनवत्यः सत्यं नृणां न तु तदेत्य दुराशयानं विद्याश्रुतात्ययनं दानुतव क्रियाभिः सत्त्वात्मनां ऋषभ दे यशसि प्रवृत्त सत्सत्यः श्रवणसंप्रतिया यदा स्यान्नस्तवाङ्ग्रे अशुभाशयतो मकेदुक्षेम ययो मुनिभिर् आत्र हृदयो यदह्यमाणः य सात्पदिः समविभूतय आत्मबद्धिर्योगे अच्युतः समनसः स्वरतिक्रमाय यश्चिन्यदिः प्रयतपाणिभिर् अत्परात्नो प्रया निरुक्त विदिनेश हविर्गृहीत्वा अध्यात्मयोग उदयोगिभिर् आत्ममायां जिज्ञासुभिः परमभागवतिः परिष्टः पर्युष्टया रविभुः वनमालयेयं संस्वर्तिनी भगवति प्रतिपत्निवच्चैः सुप्रीतम् अमुयार्हणम् आददन्नो भूय सताङ्ग्रि अशुभाशयतो मे केतुस्त्रिविक्रम इदस्त्री पदत्पदाहो यस्ते भयकरो असुरदेव वर्चम्बोः स्वर्गाय साधुष कलेशतराय रुवमन पादपमान भगवन्ने भजतामहं नः नस्योदघा वयस्य वशे भवन्ति ब्रह्मादयस्तनप्रतहो विदुरात्यमाणः कालस्य दे प्रकृतिपूरुषयो परस्य संनस्तनेस्तनोत् शरणः पुरुषोत्तमस्य अस्यासिहेद्रुपदयस्थिति संयमानम् अव्यक्तजीवमहदामपि कालमहुः सोऽयं त्रिनाभिर् अखिलपचये प्रवृत्तकालो कविररये उत्तमपुरुषस्त्वं तत्तपमानसमधिकं यया स्ववीर्यं दत्ते महन्तमिव गर्वम् अमोघवीर्यः स्वयं दयानुगतः आत्मनः अन्तकोशं हैमं ससर्ज बहिराभरणैरुपेदं तस्तस्तुषश्च जगतश्च भवान् अधीशो यन्माययोत्तगुणविक्रिययोवनीतान् अत्राञ्जुषन्नभि ऋषिकपदे न लिप्तो ये अन्यः स्वतः परिहृतादपि पिप्यति स्म स्मायावलोक लवदर्शित भावहारि ब्रोमण्डल रहितसौरथम् अन्त्रसौण्डैः पत्न्यश्च षोडश सकर्षम् अनङ्गबाणे यस्येन्द्रियं विमोदितं करणेन विभ्यस्तवामृतखदोदं वः स्त्रीलोक्याः पादा वणे च सरितः शमलानि हन्तुम् आनुषभं सुधिभिरङ्ग्रिजम् अङ्गसङ्गस्तीर्था स्वयं तीर्थाद्वयं शोषशतस्त उपस्मृतिं स्पृशन्ति बादरायणिर्वाच इत्यभिष्टोय विबुधः शेषः सदत्रिर्हरिम् आप्य बालसद गोविन्दं प्रणम्य अम्बरम् आश्रितः ब्रह्मवाच भूमिर्भारावधारायः पुरः विघ्नापितः प्रभो त्वम् अस्माभिः अशेष आत्मं तत्तथैव उपादितं धर्मस्य स्थापितः सत्सु सत्यसन्देशवैत्वया कीर्तस्य दक्षविक्षिप्तः सर्वलोकमलापः अवधिजे यदुर्वंशं वंशहे विप्रत्यरूपम् अनुत्तमं कर्मनुत्तमवत्ताहितायः जगदो अकृतः यानि ते चरितानीशः मनुष्यः साधव कलहो शृण्वन्तः कीर्तयन्तश्च करिष्यन्ते अञ्जसा तमः यदुर्वंशावधिर्नस्य भवदः पुरुषोत्तमः सारस्यतं यदीयाय पञ्चविंशतिकं प्रभोः नादनः ते अखिलाधारः देवकार्य अवशेषितं कुलं च विप्रसापेन नष्टप्रायम् अबुद्धितं तदाम परमं विश्वस्य यदि मञ्जसे सलोकं लोकपालं न पाहि वैकुण्ठकिङ्करान् श्रीभगवानुवाच अवतारितं ये तन्महि यदात्त विभूतेश्वर यतं वहि कार्यमखिलं भूमिर्भारो
अवधारितः तदिदं यादवकुलं वीर्यशौर्यश्रियोत्ततं लोकं चक्षुक्षत्तरुत्तं मे पेरयेव महार्णवः यत् असंहृत्य गोदानं यदनं विपुलं कुलं हस्तस्म्येन लोक अयम् उत्कलेन विनङ्क्ष्यति इदानीं न अर्थकुलस्य तेजसा पतः यास्यामि पवनं ब्रह्मण एतदन्ते दवाणक शिशुवाच ये त्यक्तो लोकनाथिनः स्वयं बहु प्रणिपत्यतं सखदेव गणेर्देवः स्पदामः समुपत्यत अदतस्य महोत्पादन द्वारपत्यं समुत्थितान् वैलोक्य भगवानाः यदवृत्तान् समापतान् श्री भगवानुवाच एतभिः स महोत्पादा व्युत्तिष्ठन्तिः सर्वतः शापस्य न कुलस्यासत्य ब्राह्मणेभ्यो पितृत्ययः न वस्तव्यं विहास्माभिर्जिजीविषुभिर् आर्यकाः प्रवासं स महत्पुण्यं यास्यामो आत्येवमाचरम यत्तस्नात्मा दक्षसापात् गृहीतो यक्ष्मणोर्दुरात् विमुक्तकल्पिषात् सत्यपे च पुनः फलोदयं वयं च तस्मिन् आप्लुत्यः तर्पयित्वा प्रथमं शरणं भोजयित्पोषितो भोषिचो नानागुणवदान्तसा देशदानानि पात्रेषु शत्रुयोक्ता महान्तिभिः विजिनानिः तरिष्यामो दानेनोभिरिवार्णवं शिशुवाच एवं बहुधा आदिष्टः यादवः कुलनन्तरः गन्तुं किदतीयस्तीर्थं स्यन्दनान् समयुयुजन् तान् निरीक्षोत्तपराचन् सत्त्वः बाहोदोदितं दृष्ट्वारिष्टानि घोराणि नित्यं कृष्णमनुव्रतः विविक्त उपसङ्गम्यः जगदाम् ईश्वरेश्वरं प्रणन्द्य सरसा पादु प्राञ्जलिस्तमभाषत उतवाच देवदेवेश योगेश पुण्यश्रवणकीर्तनः संहृत्यैतत् कुलं दूणं लोहं सन्त्यक्ष्यते भवान् विप्रसावं समर्थभिः प्रत्यहन्न यदीश्वरः नाहं तवाङ्घ्रिकमलं क्षणात्तमपि चेकेशव त्यक्तुं समुत्सहे नादस्वतां नयं मामवि दैवक्रीडितं कृष्ण ऋणं परममङ्गलं कर्णपीयूषम् आस्वाद्यः त्यजन्त्यन्यस्पृहां जनः शय्यासनाडनस्तानं स्नानक्रीडा आसनादिषु पतं त्वं प्रियम् आत्मानं वयं भक्तस्त्यजेमहि त्वयोभुक्तशगन्धवासो अलङ्कारचर्षिताः वशिष्ठभोजितो दासस्तवः मायां जयेमहि पादरशनाय ऋषभः श्रवण पुत्रमन्त्रिणः ब्रह्म किं धाम ये जानते शान्ता संयासिनो अमलाः वयन्तिः महायोगिन प्रमन्तकर्मवत्मसु तत्वार्तयां तरिष्यामस्तावहि दुस्तरं तमः स्मरन्त कीर्तयन्तस्ते कृतानि हि गरितानि च कच्चित् स्मृतेक्षणस्पेलीन् चन्द्रलोकं विडम्बणं शिशुवाच एवं विख्या विदोरासन भगवान् देवकी सदः एकान्तनं प्रियं वृत्यमुत्तमं समाभाषत इति श्रीमद्बाहुदे महापुराणे पारमहंस संहितायाम् एकादशस्कन्धे षष्ठोऽध्यायः श्री नमः श्री नमः श्री नमः गोपिकार्जुनस्मरणं गोविन्द गोविन्द जय जानकीकान्तस्मरणं जय जय राम राम अधसप्तमोऽध्यायः श्रीभगवानुवाच यदा तमा महाबाह तच्चिकीर्षितं ये वद्मे ब्रह्म भवो लोकबलः स्वर्वासमं मे अभिकाङ्क्षिणः मया निष्पादितदेवकार्यमशेषतः यदत्तम् अवतीर्णः अंशेन ब्राह्मणातिथः कुलं वहेशापनिर्दग्धं लक्ष्यन्ते अन्योन्यविग्रहात् समर्थः सप्तमे लक्ष्मीयदां पुरीं च प्लावयिष्यति यस्य वायं मया त्यक्तो लोकायं नष्टमङ्गलः भविष्यति अचिरात् साधुः कलिनाभिनिराकृतः न वस्तव्यं त्वयैवेह मया त्यक्ते महीतले जनो अधर्मरुचिर्भद्र भविष्यति खलु युगे जनो अधर्मरुचिर्भद्र भविष्यति खलु युगे त्वं तु सर्वे परित्यज्य स्नेहं स्वजनपन्तुषु मय्यावेश्य मनसंलक्ष्य समुद्रक् विचरस्पर्गां यदिदं मनसा वाचः चक्षुषां श्रवणादिभिः न स्मरं गृह्यमाणं च वृत्तिः मायां मनोरमयं वंसायुक्तस्य नानार्थः भ्रमस गुणदोषवाक् कर्माकर्म विकर्मेधिः गुणदोषद्वयो निबृदा तस्मात् युक्तेन्द्रियक्रामः युक्तचित्त इदं जगत् आत्मनिक्षस्व यदम् आत्मानं मयि अधीश्वरे ज्ञानविज्ञानसंयुक्त आत्मबोधः शरीरिणाम् आत्मानुभव दुष्टात्मा आन्दराये विहन्यसे दोषबुद्ध्यो उभयादीदो निदेशां निषेधान्न निवर्तते गुणबुद्ध्यर्चन विहितं न करोति यथार्भकः सर्वबोधसुखशान्तः ज्ञानविज्ञाननिश्चयः पश्यन् मतात्मकं विस्मन्न विपच्येत वै पुनः शिशुवाच इत्यादिष्ट भगवतः महाबाहपदो नृभवत्तभः प्रणिपत्याः तत्त्वजिज्ञासुरच्युतं कुतोवाच योगेश योगविन्यास योगात्मन्य योगसम्भव निश्चयसाय मे प्रोक्तस्त्यागः संन्यासलक्षणः
त्यागो अयम दुष्करः भवन् कामान विषयात्मभिः सदलं त्वयि सर्वात्मन् अव्यक्तयदि मे मदिः स्वहं ममाहमिति मूढमतिर्विघाडस्तन् तन् विघाडस्तन्मायिजा विरचितात्मनि साडपन्ते तत्त्वाञ्जसा निगदितं भवता यदाहं संसादयामि भगवन् अनुसादिवृत्त्यं सात्यसिदे त्वदृशम् आत्मना अन्यं वक्तारमीश विभूतेष्वपि नानुभवसक्षे सर्वे विमोहितधियस्तव मायिये मे ब्रह्मादयस्तनुभृतो बहिरत्तपावः तस्मात् भवन्तम् अनवत्यम् अनन्तभारं सर्वज्ञम् ईश्वरम् अहुण्डविहुण्डधिष्ण्यं निर्वाणधीरहमुः यजिनाभितो नारायणं नरसकं शरणं प्रपद्ये श्रीभगवानुवाच प्रायेण मनुजा लोके लोकतत्त्वविचक्षणः समुत्तरन्ति ह्यात्मानम् आत्मनैव अशुभाशयत् आत्मनो पुनरात्मैवः पुरुषस्य विशेषतः यत् प्रत्यक्ष अनुमानाभ्यां श्रेयो असु अनुविन्तते पुरुषत्वच्च मां धीरः साङ्ख्ययोगविशारदः आविस्तरं प्रपश्यन्ति सर्वशक्त्युपब्रह्मितम् एतत् विचित्र एकत् वित्रचतुष्पादो एकत्रिचतुष्पादो बहुपादस्तदापतः बह्व्यः सन्ति पुरः सृष्टास्तासां मे पौरुषी यत्प्रिया अत्र ममार्गयन्त्यर्था युक्ता हेतुभिर् ईश्वरं गृह्यमाणैर्गुणैर्लिङ्गैर् आख्राह्यमनुमानतः अत्र उदाहरन्तीम् इमम् इतिहासं पुरातनम् अवधूतस्य संवादं यदोरमिदं तेजसः अवधूतं त्यजं कश्चन चरन्तमकुतो भयं कविनिरीक्ष्य तत्तरुणं यद् पप्रच्छ धर्मवित् यदुपप्रच्छ धर्मवित् यदुवाच कुतो बुद्धिरियं ब्रह्मन् अवतुः सुविशारदः यामा सत्य भवां लोकं विद्वां शरदि बालवत् पायो धर्मार्थकामेषु विवित्सायं च मानदमः हेदनैवः समीहन्ते आयुषो यशस्श्रियः तं तु कल्पः कविर्दक्षः सुभगः अमृतभाषणः न गत्तानेहसे किञ्चित् जगन्मत्त पिशाचवत् जनेषु तह्यमानेषु कामुलोपदवाक्रिणा न दप्यस्य अक्रिणा मुक्तो गङ्गाम्बस्त इवत्विभः त्वं हि नृनः पृच्छतां ब्रह्मन् आत्मन्यानन्तकारणं गृह्य स्पर्शविहीनस्य भवतः केवलात्मनः श्रीभगवानुवाच एतनैव महाबाहो ब्रह्मण्येन सुमेधसः पृष्टः सभाजतः प्राह प्रश्रयावणदं द्विजः ब्राह्मणवाच सन्ति मे करव राजन् बहवो बुद्ध्युपाश्रिताः यदो बुद्धिमुपादायः मुक्त अडामीह तान् शृणु पृथिवी वायुराकाशम् आवो अग्निश्चन्द्रमा रविः कबोधो अजगरः सिन्धु पतङ्गो मधुकृतराजगजः मधुः हरिणो मिणः पिङ्गलो कुरुरार्भकः कुमारी शरकृत् सर्वपूर्णनाभिः सुभेशकृत् ये देमे गुरवो राजं चतुर्विंशतिराश्रिताः शिक्षः वृत्तिभिर् ये देशम् अन्धशिक्षन् इहात्मनः यदो यदनुशिक्षामि हि यदा वा आहुषात्मज तत्तथा पुरुषव्याघ्रनिबोधः कथयामि दे बोधिम् आक्रम्यमाणो अभिः पदेरोः दैववशाणुकैः तत्त्वान्न चलन्मार्गात् अन्धशिक्षं शिथिर्वृतम् सत्त्वपरात् सर्वेः परात्तैकान्तसम्भवः साधुः शिष्य शिक्षेत भूपृत्तो नरशिष्यः परात्मदां प्राणविद्यैव सन्दृश्यन् मुनिर्दैवेन्द्रियप्रियः ज्ञानं यदा नरस्य नाभिगिर्येत वाङ्मनः विषयेष्वाभिषन् योगी ज्ञानधर्मेषु सर्वतः गुणदोषव्यपेत आत्मा न विसज्येत वायुवत् पातिवेश्विकदेहेषु प्रविष्टस्तत्तु गुणाश्रयः गुणेन युज्यते योगी गन्धैर्वायुरिवात्मदृक् आन्तर्हितस्य स्थिरजङ्गमेषु ब्रह्मात्मभेन समन्वयेन व्याप्त्याद्व्यवच्छेदम् असङ्गमात्मनः मुनिर्नवस्त्वं विदुतस्य भावयेत् देवजो आवन्नमयैर्भाविर्मेघाच्चैर्वायुनेरितैः न स्पृश्यते नपस्तत्तत् कालसृष्टिगुणैः पुमानस्वच्छः प्रकृतितः स्निग्धो माधुर्यस्तीर्थभूर्नाम मुनिपुणात्यपं मित्रम् इक्षोपस्पर्शकीर्तनैः तेजस्वी तपसा युक्तः दुर्दशोदरभाजनः सर्वपक्षाभिः युक्तात्मः आदद्धे मलमग्निवत् क्वचिच्छन्नः क्वचित् स्पष्ट अवास्यस्य अच्युतां भुङ्क्ते सर्वत्र दातॄणां दहनं प्राकुत्तराशुभं सोमायः सृष्टमिदं सत्सल्लक्षणं विभुः प्रविष्टयेदेः तत्तत् स्वरूपाग्निरिवैतसि विसर्गात्यः श्मशानान्तः भावादेहस्थिरात्मनः कालानामिह सन्दस्य कालेन अव्यक्तवत्मना कालेन शिवगवेगेन भूतानं प्रभवाप्ययुं
नित्याभिन्न दृश्यते आत्मनः अत्र यदा चिदृशां गुणैर्गुणानुपादत्ते यदा कालं विमुञ्चति न तेषु युज्यते योगी गोभिर्युवा इव गोपतिः नृत्यते स्वेन भेदेन व्यक्तिस्तैव तत् गतः तोक्षते स्थूलम् आत्मा चावस्थितो अर्कवत् नादिस्नेहप्रसङ्गो वा कर्तव्य क्वापि केनचित् कुर्वन् विन्तेत सन्तापं कपोदैव दीनतिः कपोदः कञ्चन अरण्ये तदनीडः वनस्पतः कपोत्या बाल्यजा सात्तमुवास कदाचित् प्रसमाः कपोदः स्नेहगुणितः हृदयो गृहधर्मिणे दृष्टं दृष्ट्याङ्गमङ्केनः भृत्यं भृत्या भवन्ततुः सय्यासनाडनस्तान वार्ता क्रीडा आसनादिकं वेदिनी भूय पश्चात् चेरतुर् अणरादिशो यं यं वाञ्छति सा राजस तर्पयन्त्यानुकम्पिता तं तं समयन्ते काममय कृष्णेनाप्य अजितेन्द्रियः काबोधि प्रथमं कल्पं गृह्णीतिः काल आगते अण्डानि शुशिपे नीडे स्वपत्यो सन्निधौ सदे देशकाले व्यजायन्त असिदा अवयवः हरिः शक्तिभिर्दुर्विभाव्याभिः कोमलाङ्गधनुरुहः तजा पुपुषुधुः पीतौ दम्पतिः पुत्रवत्सलौ शृण्वन्तौ क्वचितं दासं निर्वतः कलभाषितः दासं प्रदत्तः सुस्पर्शः क्वचिदै मुक्तचेष्टितः प्रद्युद्गमैरादीनानां पितरः मदमापुदुः स्नेहानुबद्धहृदयो अन्योन्यं विष्णुमायः विमोहितौ दिनोदयोः शिशुनं भूभूषुधुः प्रजाः एकदः जग्मदस्तासाम् अन्नान्तं तौ कुटुम्बिनौ परितः कारणे तस्मिन् अर्थिनौ चेर्दश्चिरं दृष्ट्वा तां लुप्तकः कश्चित् यथोच्चावदो वनेश्वरः चक्रे आदित्य चरतः स्वालयान्तिके कबोदिश्च प्रजाद्घोषे सदोत्सुकौ कदो भूषणमादायः स्वनीडमुपजग्पदुः कबोधिः स्वात्मजानपेक्षः बालकञ्चालसम्प्रदान् तान् अप्यतावत् क्रोशन्ति क्रोशदुःखितः सासतुन् स्नेहगुणितः देनचित्ता च मायया स्वयं चापद्यते चित्ता चिचा पतन् पश्यन्ति अपस्मृतिः कबोधचात्मदान् वर्तान् आत्मनः आप्यधिकान् प्रियान् भार्यं चात्मसमां देनः बललाभ आदिदुःखितः अहो मे पश्यतापवायम् अल्पपुण्यस्य दुर्मतेः अतृतस्य अकृतात्तस्य गृहस्त्रैवर्गिको हतः अनुरूपानुकूला च यस्य मे पदिदेवतः शून्यगृहे माम सन्त्यच्च बुद्धैः स्पर्ध्यादि स्वादभिः स्वयं स्वाहम शून्यगृहे दीनः मृतदारो मृतप्रजः यजे विषये किमर्थं वा मृदुलः दुःखजीवितः तांस्तदैव आवृतान् मृत्युग्रस्तान् विशेषतः स्वयं च गर्भणः शिक्षु पश्यन्त आप्यापुदो आपदत् तां लुप्तः क्रूरः कबोधं गृहमेदिनं कबोधकान् कबोधिं च चित्तातः त्रययो गृहम् एवं कुटुम्ब्य शान्तात्मः दन्तरामः पदत्रिवत् कृष्णं कुटुम्बं कृपणः सानुपन्त अपसीदति य प्राप्य मानुषं लोकं दिक्तिद्वारम् अवावृतं गृहेषु भगवत् शक्तस्तमारूढाच्युतं विदुः ಇದು ಶ್ರೀಮದ್ ಬಾಹುದೇ ಮಹಾಪುರಾಣ ಪಾರಮಹಂಸ ಸಂಹಿತಾಂ ಏಕಾದಶಸ್ಕಂದೆ ಸಪ್ತಮೋಧ್ಯಾಯಃ ಶ್ರೀ ನಮಃ ಶರಣಮಃ ಗೋಪಿಕಾರ್ಜುನಸ್ಮರಣ ಗೋವಿಂದ ಗೋವಿಂದ ಅದ ಅಷ್ಟಮೋಧ್ಯಾಯಃ ಬ್ರಾಹ್ಮಣವಾಚ ಸುಖಮೈತ್ರೀಕಂ ರಾಜನ್ಯ ಸ್ವರ್ಗೇ ನರಕೆ ಏವ ಚ ದೇಹಿನಾಂ ಯತ್ ಯದಾ ದುಃಖಂ ತಸ್ಮಾನ್ ಯಚ್ಛೇತ್ ತತ್ಪುತಃ ಗ್ರಾಸಂ ಸುಮೃಷ್ಟಂ ಕಲಸಂ ಮಹಾಂತಂ ಶ್ಲೋಕಮೇವ ವಾ ಯಥೃಚೈವ आपदितं गृहेत आचकरो अक्रियः सयीदाहानि भूरिनिः निराहल अनुपक्रमः यदि नोपनमेत् रसो महाहिरिव दृष्टभुक् ओजसहो बलव्युतं यप्रत्य देहम् अकर्मकं सयानपीडनित्यस्तः नेहिदेन्द्रियमाणपि मुनिप्रसन्नगम्भीरहो दुर्विगाह्यो दरत्ययः अनन्तवारहक्षेभ्यः स्तिमिदोदहिवार्णवः समृद्धकामहीनव नारायणपरोमुनिः नोत्सर्भेद न शुष्येद सरिद्रिव सागरः अश्वास्त्रियं देवमायं तद्भाविरजितेन्द्रियः प्रलोभितः प्रदन्त्यन्ते अन्ते तमस्यात्नो पतङ्गवत् योषितहिरण्यवारणाम्बरादिद्रव्येषु मायारचितेषु मूढः प्रलोभितात्मा शिवभोगभुक्त्या पतङ्गवन्नश्यति नष्टदृष्टिः स्तोकं गृहेर्ग्रासं देहो वर्तेति यावतः ग्रहान् अहिंसान् आदिष्टेत् वृत्तिम् मादिकरीं मुनिः अनुप्यश्च महत्यश्च शास्त्रेभ्य कुशलो मनरः सर्पतः सारमादत्यात् पुष्पेभ्यैव षट्पदः
सायंतनं स्वस्तनमस्मान संकृष्णीरभिक्षितं मे वाणिपात्रोदरा मात्रो मक्षिगेवन्नग्रसङ्गृही सायंतनं स्वस्तनमन संकृष्णीत भिक्षुकः मक्षिकाव्यप संग्रहण सगदेन विनश्यति पदापि युवतिं भिक्षुन्न स्पशेत् दारवीमपि सुषण्ण खरीवपत्येद हरिण्यः अङ्गसङ्गतः नातिकच्यत स्तयं प्राक्तः कर्किचिन्न मृत्युमात्मनः वडादिगैः सह हन्यतः गजरन्यर्गजा यदा न तेजम न भक्यं च प्रत्यर्यत् दुःखं सञ्जितं भुङ्क्ते तदपि तच्चान्यो मधुहेवा अर्थविन्मधुः सुदुःखोपार्जिते वेत्तराशासानां गृहाशिषः मधुहेवा कृतो भुङ्क्ते यदिर्वै रथमेदिनाम ग्राम्यकेतं न शृणुयात् यदिर्वाणचरः क्वचित् शिक्षेतः हरणात् दत्तान् मृगयोर्गीतमोहितां प्रत्यपादित्रगीतान् हि ऋषन्क्राम्याणि योषितां तासां क्रीडनकः पश्य शृङ्गो मृगीसुतः जिह्वया अधिप्रमादिन्या जनो रसविमोहितः नृत्यमृच्छन् तसत्वृत्तिर्मीनस्तुः बडिशिर्यता इन्द्रियाणि जयन्त्याशु विनराहारमनीषिणः वर्जयित्वा रसनं तनिरन्नस्य वर्तते रावञ्जितेन्द्रियो न स्यात् विजितां येन्द्रियः पुमान् न जयत् स्वसनं यावज्जिदं सर्वं जिदे रसे पिङ्गलानामवेश्य आसीत् विदेहनगरे पुरः दास्यामः शिक्षितं किञ्चन निबोध द्रवणन्तनः सा स्वैरिञ्जेकतः कान्तं सङ्केत उपनिष्यति आबुद्धकाले बहित्वारि विप्रधिरूपमुत्तमं मार्ग आगच्छतो भिक्षा पुरुषान् पुरुषशभः चांशुल्कदान् वित्तवतः कान्तान् मेन अर्थकामगाः आगदेषु अभयादेषु सा सङ्केतो उपजीविनः अप्यन्तः वित्तवान् को अभिः मामुपैष्यति बोधितः एवं दुरासायः त्वस्तनेत्रा स्वार्यबलम्बदी निर्गच्छन्ति प्रविशति निशीतं समपद्यतः तस्य वित्ताशयः शुष्यते वक्त्राय दिनचेतसः निर्वेद परमजज्ञ चिन्ताहेतुः सुखावः तस्यः निर्विन्नचित्तायः गीतं शृणु यथा मम निर्वेद आशापाषाणां पुरुषस्य यथास्यसिः न ह्यङ्गजात निर्वेदो देहपन्तं जिघासति यदा विज्ञानरहितो मनुजः ममतां तव पिङ्गुलोवाच अहो मे मोहितविदतिं पश्यता अभिजात्मनः याकान्तदसतः कामं कामयेन बालिशा सन्तं समीपे रमणं रतिप्रतिप्रथमनित्यमिमं विहाय अहामतं दुःखभयादिशोकं मोहप्रदं तुच्छमहं भजे अज्ञा अहो मजात्मः परितापितो वृथा साङ्गीत्यवृत्त्यादि विकर्ह्यवार्तया स्थैरनरात् यातदृशो अणुशोच्यात् प्रेतेन वित्तम् अधिमात्मनेच्छति यदस्थितिभिः निर्मित वंशवंश्यस्तूणं त्वचा रमणकै पिनद्धम शरन्नवद्वारम् अहर्वेदत् विन्मुत्रपूर्णं मधुवैदि कान्या विदेहानां पुरे ह्यस्मिन् अहमेकैव मूर्तिः यान्यमिच्छन्त्यसत्यस्मात् आत्मदात् काममच्युतात् सर्वश्रेष्ठतमोनाद आत्मा चायं शरीरिणं तम विक्रिय आत्मनैवाहम रमे अनेन यदा रमः क्रियन्ते व्यभजन् कामाय कामदा नरः आत्यन्तवन्तो भार्यायः देवावः कालविद्युतः नूनं मे भगवान् प्रेतो विष्णुः ज्ञानापि कर्मणः निर्वेदायम दुराशायः जन्मे जातसुगावः येमैवं स्युर्मन्दवाक्यायः क्लेशा निर्वेदहेतवः येनानुबन्धं निष्कृत्यः पुरुषः समपृच्छति देनोपकृतम् आदायः शरसा प्राम्यसङ्गताः त्यक्त्वा दुराशः शरणं रुजामि तमदीश्वरं सन्तुष्टा सततत्येतत् यदा लाभेन जीवति विहाराम्यमुनैव अहम् आत्मना रमणेन वैः संसारकोपे पतितं विषये वशिते क्षणं वरस्तम कालाहिनः आत्मानं क अन्यस्त्रादुम् अधीश्वरः आत्मविख्यात्मनोगोप्तः निर्वेद्यते यदाखिलात् अप्रमत्त इदं पश्येत् रस्तं कालाहिना जगत् ब्राह्मणवाच एवं व्यवसितम् अधिर्दुराशम कान्ततः सजाम चित्तोपशमम् आस्ताय संयमुपविवेशः स आशा हि परमं दुःखं नैराश्यं परमं सुखं यदा सञ्चित्य कान्ताशं सुखं शुश्वाप पिङ्गला इति श्रीमद्भागवते महापुराणे पारमहंस्यां एकादशस्कन्धे अष्टमोऽध्यायः श्यारे नमः श्यारे नमः गोपिकार्जुनस्मरण गोविन्द गोविन्द।
अथ नवमोऽध्यायः ब्राह्मणवाच परिग्रह हि दुःखाय यत् यत्प्रियतमं नृणाम् अनन्तं सुखमाप्नोति तत् विद्वान् यस्त्वहिंसनः सामिषं क्रोधं जग्मुर्बलिनो ये निरामिषः तदामिषं परित्यज्य स सुखं समभिन्तत न मे मान अवमानस्तो न चिन्तो गेहं पुत्रीणाम् आत्मक्रीडा आत्मरतिर् यचरामिह बालवत् तत्त्वापि चिन्तया मुक्तो परमानन्त आप्लुतौ यो विमुक्तो जडो बालो यो गुणेभ्यः परं कतः क्वचित् गुणमार्हि त्वात्मानं गुणान् प्रथमागतान् स्वयं दान अर्हयामास कृपाभिः यादेषु पन्तुषु देशम् अब्जवहाराप्तं शालिन्य रहसि पार्थिवः अवग्नन्त्य प्रकोष्ठश्चाचक्रः शङ्कास्वनं वहत् सा तत् जुगुप्सितं मत्वा महति विरीडिता ततः प्रपञ्चैकैकशः शङ्कानत्वतः पाण्ड्योरशेषयत् उभयोरप्यवोत् घोषो ह्यपक्नन्त्याः स्म शङ्कयोः तत्राप्येकं निरपिदत् एकस्मान् अपपत् तुणिः अन्धशिक्षमिमं तस्य उपदेशम् हरिन्तम लोकान् चरन्ति एतान् लोकतत्त्वविवत्सया वासे बहूनां कलहो भवेत् अर्थः तयोरपि एक एव चरेत् तस्मात् प्रमादे एव कङ्कणः मनः एकत्र संयोज्य जितश्वासो जिदासनः वैराग्याभ्यासं योगिनः त्रियमाणम् अदन्त्रितः यस्मिन् मनोलप्तपदं यदेतश्चनैः शनैर्मुञ्चति कर्मरेणुं सात्वेन वृत्तनः रजस्तमश्च विदूयः निर्वाणम् उपैत्यनिन्तनं यदि आत्मनि अवरुद्धचित्तो न वेद किञ्चित् बहिरन्तरं वः एतेषु कालो द्रौपदीं प्रचन्तमिषो गतात्मा न तदर्श पार्श्वे एकचर्यनिषेधः स्यात् अप्रमत्तः गुणाश्रयः अलक्ष्यमाण आचार्यमुनिरेखो अल्पभाषणः बहारम्भ अधिदुःखाय प्रबलश्चात्रुव आत्मनः सर्वपरकृतं वैष्णव प्रवेश्य सुगमे दते जगो नारायणो देवः पूर्वसृष्टं समायया संरत्य कालकलयः कल्पान्त यदमीश्वरः एकः एव अद्वितीयो अवत् आत्माधारो अखिलाश्रयः कालेन आत्मा अनुभावेनः स्वसाम्यं निदासु शक्तिषु सत्त्वादिषु आदिपुरुषः प्रधानपुरुषेश्वरः परावराणं परमास्ते कैवल्यसंस्थितः केवल अनुभव आनंद संदेहो निरुपाधिकः केवल आत्मानुभवेनः स्वमायां त्रिगुणात्मिकां संशोभयन् सृजत्यादौ तयः सूत्रमरिन्तमः तामः स्त्रीगुणां व्यक्तिं सृजन्ति विश्वतमुखं यस्मिन् प्रोतमिदं विश्वं येन संसरते पुमान् यतो नाभिर् यदि दूर्नाम सन्तत्य वक्ततः तया विभक्त्य भूयस्तां ग्रसत्येवं महेश्वरः खण्डिपर्व यत्र यत्र मनोः देहि धारयेत् सकलं धिया स्नेहद्वेषात् भयात् भाभिः यदि यादि तत्तत् स्वरूपदाम क्रीडः पेशत् श्रुतं ध्यायन् कुट्यां ध्येन प्रवेशितः यादि तत्सात्मताम् आजन पूर्वरूपम् असन्त्यजन् एवं गुरुप्य वेदप्य ऋषा येषा मे शिक्षितापतिः स्वात्मोपशिक्षितां भक्त्यं शृणुमेद् वदत प्रभुः देहो गुरुर्ममः विरक्ति विवेक हेतुर्विप्रस्म सत्त्वनिधनं सदात्युदर्कम् तत्त्वजनेन विमृशामि यदा ददापि पारक्यमित्यवसितो विश्राम्यसङ्गः जायात्मजातं पशुपत्य गृहात् वर्गान् पृष्णादि यत्प्रिय चिकित्सुतया वितन्वन् स्वान्ते सकृत्स्म वदन्त धनसदेह सश्वास्य बेजम् अवसीदति वृक्षमद्धर्मा जिह्वैगदो अमुम् अवकर्षति कर्षितशा शिष्णो अन्यतस्त्वकुतरं श्रवणं कुतश्चित् प्राणो अन्यतश्च चबलतृक् क्वच कर्मशक्तिर्भक्त्या सपत्य इवगेहपदिं लुणन्ति षष्वा पुराणि विविधानि अचय आत्मशक्त्या वृक्षान् सरीसृप पशून् प्रकदंशमत्स्यान् दैस्तैरदुष्टहर्यः पुरुषं विदाय ब्रह्मापलोकदर्शनं मुदमापदेवः लब्ध्वा सुदुर्लभमिदं बहुसम्भवान्ते मानुष्यमत्यतम् अनित्यमभीहधीरः दुर्लभं यतिर्न पदेत् अणुमृत्यु यावन्निःश्रेयसाय विषय खलु सद्वदः स्यात् एवं सञ्जातवैराग्यः विज्ञानालोक आत्मनिः विश्रामि महिमेदं मुक्तसङ्गो अहङ्कृतिः न ह्येकस्मात् गुरोर्ज्ञानं सुस्थिरं स्यात् सुपुष्कलं ब्रह्मैदत् अत्यधिकं बहिर्गीयते बहुदर्शिभिः श्रीभगवानुवाच त्यक्त्वा संयतं विप्रस्थम् आमन्त्र्य गभीरधिः पन्थिराप्यत्युतो राज्ञालयो प्रेदो यदा कथम
अवधूत पच श्रुत्वा पूर्वेशं न स पूर्वजः सर्वसङ्गविनिर्मुक्तः समचित्तो बभूवः வீட்டுக்கு வந்துடணும் எப்படியாவது அந்த உமாபதி பையன் வீட்டுக்கு வந்து உமாபதி வீட்டுக்கு வந்துடணும் சுவாமி பிரார்த்தனையாக சரி பிரார்த்தனையாக கண்டிப்பாக பலனாக இதே கேட்கும் உமாபதி பையன் வீட்டுக்கு வர முடியாது சரி கிருஷ்ணா சிவ கிருஷ்ணா இது ஸ்ரீமத் பாகவதி மகாபரணபாரம் சமிதாம் ஏகாதசஸ்கந்தே நவமோத்தியாயः ஸ்ரீ ஹரே நமः ஸ்ரீ ஹரே நமः ஸ்ரீ ஹரே நமः கோபிகார்ஜுனஸ்மன கோவிந்த கோவிந்தா எப்படியாவது உமாபதி பையன் நல்லபடியாக வீட்டுக்கு வர முடியாது ஸ்ரீ கிருஷ்ணா ராதே கிருஷ்ணா நம இந்த பாகவத்தில் பண்ணா கேட்குறேன் சுவாமி ஸ்ரீ சுவாமி அது दशमोऽध्यायः श्रीभगवानुवाच मयोदिदेषु अवहितः स्वतन्त्रेषु मदाश्रयः वर्णाश्रम कुलाचारमहात्मा समाचरेत् अन्वीक्षेत् विशुद्धात्मदेहिनां विषयात्मनां गुणेषु तत्त्वज्ञानिनः सर्वारम्भविपर्ययं शुप्तस्य विषयालोको जायते वा मनोरथः ज्ञानात्मकत्वात् विपुलस्ततः वेदात्मदीर्घुणैः निवृत्तं कर्मसे वेदप्रवृत्तं मत्परस्त्यजेत् जिज्ञासायां सम्प्रवृत्तो न क्रियतु कर्मचोदनां यमानवीक्ष्णं चेविदः नियमान् मत्परः क्वचित् मदभिज्ञं गुरुं शान्तम् उपासीद मतात्मकम् अमान्यमत्सरः दक्षः निर्ममः दृढसौहृदः असत्परः अर्थजिज्ञासुर् अनसूयुरमोघवाक् जायापत्यगृहक्षेत्रः स्वजनत्रविणादिषु उदासीनं समं पश्यन् सर्वेषु अर्थविमात्मनः विलक्षणः स्थूलसूक्ष्मात् देहदात्मेक्षिता स्वदृक् यदग्निदारुणदाह्यात् दाहु अन्यप्रकाशकः निरदत्त अणुबृहन् नाणात्वं तत्कृतान् गुणान् अन्धप्रविष्ट आदत्त एवं देहगुणान् परः यो असुवगुणैर्विरचितो देहो अयं पुरुषस्य हि संसारस्तन्निबन्तो अयं पुंसः वेत्यान्सितात्मनः तस्मात् जिज्ञासया आत्मानम् आत्मस्थं केवलं परमसङ्कल्पः निरसेदत् वस्तुबुद्धिं यथाक्रमम् आचार्यो अरनिरात्य स्यात् अन्धे वास्य उत्तरारणिः तत्सन्तानं प्रवचनं विद्यासन्धिः सुखापहः वैशारदि सादिविशुद्धबुद्धि दुणोदिमायां गुणसम्प्रसूतां गुणां च सन्तह्य यदात्मवेदत् स्वयं च साम्यत्यसमित् यदाग्निः आदेशं कर्म कर्तॄणां भक्तानां सुखदुःखयोः नाणत्वमत नित्यत्वं लोककालकम् आत्मनां मन्यसे सर्वभावानां संस्थः आत्मत्तिकी यथा तत्तदाकृतिभेदेन जायते विद्यते क्षतिः एवमप्यङ्ग सर्वेषां देहिनां देहयोगतः कालावयपदः सन्धिभावः जन्मादिगासकृत् अत्रापि कर्मणां कर्तुः अस्वातन्त्र्यं च लक्ष्यते भक्तस्य दुःखसुखयोः कोन्वत्तः विवशं दशेत् न देहिनां सुखं किञ्चित् विद्यते विदुषामपि तदा च दुःखमवोढनः हृदा अहङ्करणं परं यदि प्राप्तिं विदा विघातं च जानन्ति सुखदुःखयोः ये अप्यर्थः न विदुर्योगं नित्यन्न प्रभवेत् यथा कोन्वत्तः सुखयत्येनं हामव मृत्युरन्तिके आघातं नीयमानस्यः अत्यस्यैव न दुष्टितः श्रुतं च दुष्टवत् दुष्टं स्पर्तासूयात्ययैः बह्वन्तराय कामत्वात् कृषिस्वच्छाभि निष्फलम् अन्तराये अभिहत यदि धर्मस्वनुष्ठितः तेनाभिजितं स्थानं यतः गच्छति तत्क्षण ताक्षणेष्पदेवतायज्ञः स्वलोकं व्याधियाज्ञिकः वञ्चितः देवदत्ते रात्रः भोगान् दिव्यानुचार्चितान् स्वपुण्योपचितिः सुप्रः विमाण उपगीयते गन्धर्वैर्विहरन् बन्तिः देवीनां प्रत्यवेशतृक् स्त्रीभिः कामगयानेन किङ्किनी चालमालिना क्रीडनन् वेदात्मपादं सुराक्रीडेषु निर्वृतः तावत् प्रमोदतिः स्वर्गे यावत् पुण्यं समाप्यते क्षीणपुण्यः पदत्य अर्वाक् अनिच्छन् कालचालितः यत्यधर्मरतः सङ्गतसुतं वाजितेन्द्रियः कामात्मप्रवणः लुप्तः सैनः बोधविहिंसकः पशुनविदिनः आलप्यः वेदबोधगणान् यजन् नरकान् अपशः जन्तुकर्तः यात्युल्पणं तमः कर्माणि दुःखोदर्काणि कुर्वन् देहेन दैः पुनः देहमापजते यत्र किं
देहमापजते तत् किं सुखमत्यतिर्मिनः लोकानां लोकपालनं मद्भयं कल्पजीविनां ब्रह्मण अभिभयं बद्धः त्रिवरात्तपरावर्युषः गुणाः सृजन्ति कर्माणि गुणः अनुसृजते गुणान् जे वस्तुगुणसंयुक्तो भुङ्क्ते कर्मबलान्यसौ यावत् स्यात् गुणैर्वैषम्यं तावत् नानात्वम् आत्मनः यावत् पारतन्त्र्यं तदैव हि यावदस्त्य अस्वतन्त्रत्वं तावदीश्वरो वयं ये यदत् समुपासीरंस्ते मुह्यन्ते सुचार्पिताः कालात्मा आगमो लोकः स्वभावो धर्म एव च इति मां बहुधा राहुर्गुणव्यधिकरे सदि उतवाच गुणेषु वर्तमानाभिः देहजेषु अणुभावृतः गुणेनः बध्यते देहि बध्यते वा कथं विभो कथं बध्यते विहरेत् कैर्वा न्यायेद लक्षणैः किं वञ्चितोद विसृजेत् चैदासीद यादिवः एतदच्युत मे ब्रूहि प्रश्नविदं वर नित्यमुक्त नित्यवत् एक एवेदि मे भ्रमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादशस्कन्धे भगवदुत्तमसंवादे दशमोऽध्यायः शरणः गोपिकार्जुनस्मरण गोविन्द गोविन्द। जय जानिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय। अदे एकादश अध्याय श्री भगवानुवाच भक्त मुक्त वाक्यो क्यों भक्त श्री भगवानुवाच भक्त मुक्त इति व्याख्या गुणदोमेन वस्तुतः गुणस्य माया मूढत्वान्न मे मोक्षो न बन्धनं शोकमोह सुखं दुःखं देहपत्यश्च मायः स्वप्नः यथा आत्मनः स्यादि संशतिर्न तु वास्तवी विद्या मम धनुः विद्युत्तव शरीरनाम मोक्षबन्धकरिः आत्यः मायया मे विनिर्मिते एकस्यैव ममांसस्य जीवस्यैव महामतिः बन्धस्य अविद्याणादिर्विद्यया च तदेतरः अर्थवत्तस्य मुक्तस्य वैलक्षण्यं वदामि ते विरक्तधर्मिणस्तो दादस्तदयोरेकधर्मिणे सुवर्णवेदो सदृशो सुगायुः यदृच्छेदो यदनेडो च वृक्षे एकस्तया गादिति पिप्पलान्न मन्यो निरन्नापि बलेन भूयान् आत्मानमन्यं च स वेदविद्वान् अपिप्पलादो न तु पिप्पलादः य विद्यया युक्ते सदो नित्यबद्धो विद्यामयो य सदो नित्यमुक्तः देहस्थोऽभिन देहस्थो विद्वान् स्वप्नात् यदोत्थितः अदेहस्थो अभिविदेहस्थः कुमुदिः स्वप्नतृप्त यदा इन्द्रियार्थेषु गुणेषु च गृह्यमाणेषु अहङ्कुर्यान्न विद्वान् यस्ताभिक्रियः दैवादीने शरीरस्मिन् गुणभाव्येन कर्मणः वर्तमानः अभूतस्तत्र कर्तास्मीति निबध्यते एवं विरक्तशयनः आसनाडनमञ्जने दर्शनस्पर्शनात्क्राण भोजनश्रवणादिषु न तथा बध्यते वित्तस्तत्र गुणान् न प्रकृतिस्थः अभ्यसंसक्तो यदा कं सवितानिलः वैशारज्येक्षया संगशतया छिन्नसंशयः प्रतिपत्तैव स्वप्नान् नाणत्वात् विनिवर्तते यस्कः सूर्यवेदसङ्कल्पः प्राणेन्द्रियमनोधियां प्रत्यय स विनिर्मुक्तः देहस्थाभिः तद्गुणैः यास्यात्मा हिंस्यते हिंसर्येन किञ्चित् यथोच्चयः आच्यते वा क्वचित् तत्र न यदि क्रियते बुधः न स्तुविदः न विदन्तः कुर्वतः सात्प्रसाद वा अदुगुणदोषाभ्यां वर्जितः समत्रं मुनिः न कुर्यन्न वदेत् किञ्चिन्न ध्यायेत् सात्प्रसाद वा आत्मरामायणया प्रत्यः विचरेत् जडवन्मुनिः शब्दब्रह्मणि निष्णायात् परे यदि समस्तस्य समबलः ह्यदेनुमिव रक्षतः कां दुस्तदो हाम् असदिं च बाध्यां देहं पराधीनम् असत्प्रजां च एतं त्रिदिति कृतमङ्गवाचं हीनं मयः रक्षति दुःखदुःखी यस्यां नमः पावनमङ्गकर्मः स्थितद्भव प्राणनिरोधमस्त्य लीलावदारेप्सिद जन्म वा स्यात् वन्त्यां गिरां तां कुप्रियान्न धीरः एवं जिज्ञासया अवोह्य नाणत्वप्रममात्मनि अपारमेद विरज मनोः मय्यप्य सर्वगे यत्यनेषधारयेद मनोः ब्रह्मणि निश्चलम मयि सर्वाणि कर्माणि निरपेक्षः समाचर उत्तरालुर्मे कदा शृण्वन् सुभद्रलोकपावनिः आयन् अनुस्मरण कर्म जन्म चापि नयन् मुहुः मदते धर्म कामात्ताम् आचरन् मदवाश्रयः
लभते निश्चलां भक्तिं मय्युत्तम सनातनेः सत्सङ्गलब्धः भक्तिः मयि मम स उपासितः सवैः मे दर्शितं सद्भिरज्जसा विन्दते पदम् उतोवाच साधुस्तवोत्तम श्लोक साधुस्तवोत्तम श्लोक मदकीर्तृक् वितक् प्रभो भक्तिस्तयोपो युञ्चेत् कीदृशे सद्भिरातुता वेदन्मे पुरुषात्यक्षः लोकात्यक्षः जगत्प्रभोः प्रणदाय अनुरक्ताय प्रपन्नाय च कथ्यताम त्वं ब्रह्मः परमं व्योमः पुरुषः प्रकृते परः अवतीर्णासि भगवन् स्वेच्छोपात्त पृथक् विभो पृथक् वपुः श्रीभगवानुवाच कृपालुरकृतद्रोहस्तिदिक्षुः कृपालुरकृतद्रोहस्तिदिक्षुः सर्वदेहिनां सत्यसौर अनवत्यात्मा समः सर्वोपकारकः कामैरहति दान्तो मृदु सचिराकिंचनः अनिफो मितभुक्तो शान्तः स्थिरो मच्चरणं मुनिः अप्रमत्तो गभीरात्मा प्रदिमान् यदुषड्गुणः अमानिमानदः कल्पमैत्रः ललितकविः आज्ञा एवं गुणान् देवशान् मया आदिष्टान् अभि वस्वगान् धर्मान् सन्त्यज्य सर्वान् मां भजेद स पुरुषोत्तमः ज्ञात्वात् ये वै मां यावान् यश्चास्मि यादृशः भजन्ति अनन्यभावेन ते मे भक्तदमा मदा मल्लिंग भक्त जन दर्शन स्पर्शन अर्चनम परिचर्याः स्तुतिः ब्रह्म गुणकर्माणि कीर्तनम मत्कथा श्रवणे शक्तः मदनुध्यानमुत्तमः सर्वलाभोपहरणम दास्येन आत्मनिवेदनम मज्जन्म कर्म प्रदनम ममः पर्व अनुमोदनम गीतताण्डववादित्रो गोष्ठीर्मद्गृहोत्सवः यात्रा बलिविधानं च सर्वपार्श्विकपर्वसु वैदिकी तांत्रिके दीक्षः मदीय पदधारणं ममाच्यस्तापने शत्ता स्वतसंहत्य चोद्यमः उद्यानोपवना क्रीडं पुरमन्दिरकर्मभिः सम्मार्जनोपहेवाप्यं शेखमण्डलवर्तनेः गृहशुश्रूषणं मह्यं दासवत् यदमायया अमानित्वम् अदम्बित्वं तदस्य अवरिकीर्तनम् अविदेव अवलोकं मे न वयुञ्च्यान् निवेदितं यदिष्टतमं लोके यच्चाति प्रियमात्मनः तत्तन्निवेदयेन्मह्यम् अदानन्त्याय कल्पते सूर्याग्निब्राह्मणः गावो वैष्णवः कं मरुज्जलं भूरात्मा सर्वबोधानि पत्रबोधा पदानि मे सूर्यत्व वित्यजा त्रयः हविषाग्नौ यजेदतु माम् आदित्येन तु विप्राक्ये गोष्वङ्ग व्यवसादिना वैष्णवे बन्धुसत्कृत्यः यदि दिके ध्याननिष्ठयः वायुः मुख्य दियादोह्य द्रव्यस्तोयं पुरस्कृतैः स्तन्तिलहे मन्त्रहृदये भगिर आत्मनमात्मनि क्षेत्रकृतं सर्वबोधेषु समत्वेन यजेत माम दिष्णेष्वेष्विधि मातृभं सङ्गचक्रगदां भुजः युक्तं सदर्भुजं शान्तं ध्यायन् अच्युत समाहितः इष्टापूर्तेन मामेवं यजेद समाहितः लभते मयि मद्भक्तिं मत्स्मृतिः साधुसेवया प्रायेण भक्तियोगेन सत्सङ्गेन विनोत्तप नोपाय विद्यते सत्यङ्ग प्रायणं हि सदामहम् आदिदत्त परमं गुह्यं शृण्वतो यदनन्तन सुगोप्यमपि वक्ष्यामि त्वं मे वृत्त्यः सुहृत्सखाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे एकादश अध्यायः श्री नमः श्री नमः गोपिकार्जुनस्मरण गोविन्द गोविन्द जय जानिकान्तस्मरण जय जय राम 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 अथ द्वादशाध्यायः श्रीभगवानुवाच न रोदयति मां योगो न साङ्ख्यं धर्म एव च न स्वाध्यायस्तपश्चैव
तपस्त्यागो ज्येष्ठापुत्रं न दक्षिणा तदानिः यज्ञच्छन्दांसि तीर्थानिः नियमा यमः यदा वरन्ते सत्सङ्गः सर्वसङ्गावहो हिमां सत्सङ्गेन हि वैदैतेय याददानां मृगाकगाः गन्धर्वाप्सरसो नागः सितश्चारण मुख्यगः विद्याधरः मनुष्येषु वैश्यः शूद्रस्त्रियो अन्त्यजाः अजस्तमप्रकृतियस्तस्मिन् तस्मिन् युगेनगः बहवः मत्पदं प्राप्तस्ताष्टकाय आदवादयः वृषपर्वः बलिर्बाणो मयश्चाद विभीषणः सुग्रीवः हनुमान् वृक्षः अजोकृत्वा मणिपतः यादगुब्जा वृजे गुप्तः यज्ञपत्न्यस्तदा परिः दे नादीद श्रुतिगणा नोपासितं महत्तमः अवरदातप्तपरः तपसां सत्सङ्गान् मामुपागतः केवलेन हि भावेन कप्यो गावनः मृगः येन्द्यः मोडतीयो नघासितः मामियो राजसा यं न गोयोनः साङ्ख्यः दानव्रत तपो अतरिः व्याख्यास्वाध्याय संन्यासिः प्राप्नुयात् यत्नवानपि रामेण सप्तमधुरं प्रणितः स्वापल्किना मयि अनुरक्तचित्तः विगाढभावेन न मे वियोगतीव्रादयो अन्यं तदृशसुगायः तास्तः शवः प्रेष्ठतमेन नीतः मयैव वृन्दावन गोचरेण क्षणात्तवत्तः प्रणरङ्गदासं विना मया कल्पसमापुबुः दानाभितन् मय्यनुशङ्कपत्तदीयः स्वम् आत्मानमदस्तदेतं यदा समाधः पुणयो आप्तितो ये नाट्य प्रविष्ट इव नामरूपे मत्कामरमणमन्दारं अस्वरूपविदो अबलाः ब्रह्म मां परमं प्राभः सङ्गाच्छत सकर्षः तस्मात् त्वम् उत्सृज्य चोदनां प्रतिचोदनां प्रवृत्तं च निवृत्तं च श्रोतव्यं शतमेव च मामेकमेव शरणम् आत्मानं सर्वदेहिनं याहि सर्वात्मभावेनः मया स्या अहुतोभयः उतोवाच संशय शृण्वद वाचन्दवयोगेश्वरेश्वरः न विनिवर्तेत आत्मस्थो येन प्राङ्गिति मे मनः श्रीभगवानुवाच सयशजीवो व्यवरम प्रसूदिः प्राणिनः कोशेन गुहां प्रविष्टः मनोमयं सूक्ष्मोपेत्य रूपं मात्रा स्वरो पत्न इति स्तविष्टः यथा नरः के अनिलबन्तरोष्मा फलेन दारुण्य अधिमद्यमानः अणुप्रजातो वैशः समित्यतः तथैव मे व्यक्तरियं हि वाणी एवं गतिकर्मः गतिविसर्गः घ्राणो रसः दृग्स्पर्श श्रुतिश्च सङ्कल्पविज्ञानमदाभिमानः श्रुतम् अज सत्त्वतमो विकारः अयं हि जीवस्त्रिवृत् अब्जयोनिरव्यक्त एको वयसा च अत्यः विशिष्टशक्तिर्बहुतेव बाधि वेजानयोनिं प्रतिपद्यवत् यस्मिन्निदं त्वदम् अशेषमोदं बडो यतः तन्तु वेदानसंस्थः ये एष संसारतरुः पुराणकर्मात्मकपुष्पफले प्रसूते ते अस्यद्बीजे सदमूलस्त्रीनाळ पञ्चस्कन्धः पञ्चरस प्रसूतिः तसैकधागो ते सुवर्णनीड त्रिबलो अर्कप्रविष्टः अदन्ति शैकं वलमस्क्यं कृत्रा कामेचरा एकम् अरण्यवासः हंसा ये एकं बहुरूपमिज्यै मायामयं वेद स वेदवेदम एवं गुणवासनयैकभक्त्या विद्याकुडारेण चितेन तीरः विवृच्यः जीवाश्रयम् अप्रमत्तः सम्पद्य चात्मानमद त्यजास्त्रम् இது ஸ்ரீமத் பாகவத மகாபுராண பாலவம்சம் சம்ஹிதாம் ஏகாதச ஸ்கந்தே துவாதசாத்தியாயः. இந்த அத்தியாயம் ஹம்சாக்கியானம் 13வது அத்தியாயத்தோட பூர்த்தி அடையுது. 6வது நாள் பாராயணம் பூர்த்தி அடையுது. அதாவது 7வது நாள் பாராயணம் பூர்த்தி அடையுது. 8வது நாள் பாராயணம் அதாவது மகாத்மியத்தோடு 8 நாள் மகாத்மியத்தோடு 8 நாள் கணக்கு. 8வது நாள் பாராயணம் அடுத்தது 12வது ஸ்கந்தம் 13வது அத்தியாயத்தோடு பூர்த்தி அடையுது. இப்போ 13வது அத்தியாயத்தோடு இந்த ஏகாதச ஸ்கந்தம் 13வது அத்தியாயத்தோடு இப்போ இந்த 6வது நாள் சப்தாக முறைப்படி 6வது நாள் பாராயணம் பூர்த்தி அடையுது. மகாத்மியத்தோடு சேர்த்து 7வது நாள் பாராயணம் பூர்த்தி அடையுது. ராம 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 அது त्रयोदशाध्यायः श्री भगवानुवाच सत्त्वं रजस्तमेति गुणाः भवत्यर्न चात्मनः सत्यम् अन्यतमो हन्यात् सत्त्वं सत्येन चैव हि सत्त्वात् धर्मः भवेत् वर्तते पुंसो मद्भक्तिलक्षणः सात्विको उपासया सत्त्वं ततो धर्म प्रवर्तते धर्मरजस्तमः हन्यात् सत्त्ववृत्तिरनुत्तमः आशु नश्यति तन्मूलः ह्यधर्मा उभये हदे आगमो अजादेशः कालः धर्म च जन्म च ज्ञानमन्त्रादः संस्कारः तस्यैते गुणहेतवः तत्तत् सात्विकं ये वेषां यद्यत् वृत्ता प्रचक्षते
निन्तन्ति तामसं तत् राजसं तत्त्वपेक्षितं सात्विकान् एव सेवते पुमानसत्त्वविवृत्तैः ततः धर्मस्ततो ज्ञानं यावत् स्मृतिरपोहनं वेणसङ्गसजो भक्षणे त्यक्त्वा साम्यति तत्फलम् एवं गुणव्यत्ययजो देहसाम्यति तत्क्रियः तत्तो वाचे विदन्ति मत्यप्रायाणि विषयान् यतः पदमापदां तदपि पुञ्चते कृष्ण तत्कदम स कराचकवत् खखराजवत् श्रीभगवानुवाच अहमित्यान्यदा बुद्धिः प्रमत्तस्यदा हृदिः उत्सर्पति रजो घोरम तदः वैकारिकं मनः रजयुक्तस्य मनसः सङ्कल्पः स विकल्पकः तदकामः गुणत्याणात् दुःखः स्यात् दुर्मदः करोति कामवशकः कर्माण्य अभिजितेन्द्रियः दुःखदुःखानि संपश्यते रजो वेगविमोहितः रजस्तमोप्यां यतभिः विद्वान् विक्षिप्तदिः पुनः अदन्त्रितो मनो व्यञ्जने दोषदृष्टिर्न सज्जते अप्रमत्तणयं चेत मनः मयि अर्पयन् शनैः अनिर्वृणः यथा कालं यतश्वासो दितासनः वेदावन्योग आदिष्टः मत्स्यशिः फलकातिभिः सर्वोदमन आकृष्य मद्यत्ता आवेश्यते यदा उतोवाच यदा तं सनकादिभ्यो येन रूपेण केशवः योगमादिष्टवानेदत् रूपमिच्छामि वेदितं श्रीभगवानुवाच पुत्र हिरण्यकल्पस्य मानसः सनकादयः तप्तच्च पितरं सूक्ष्मं योगस्यैकान्तिकीं गतिं सनकादिवचो गुणेषु आविशते चेत् गुणश्चेतसि च प्रभो कथमन्योन्यसंत्यागो मुमुक्षोरधितितिर्षोः श्रीभगवानुवाच एवं पृष्टो महादेवः स्वयं भूतभावनः जायमानः प्रश्नबीजमनाप्यपद्यते सकर्मधिः स मामाचिन्तयत् देवः प्रश्नभारदितिर्षया तस्याहं हंसरूपेण सकाशमहमं तदा दृष्ट्वा मम त उपप्रज्यः कृत्वा पादाभिवन्तनं ब्राह्मणम् अकृतः कृत्वा प्रप्रज्युः को भवानिति इत्यहं मुनिभिः पृष्टस्तत्त्वजिज्ञासुभिस्तदा यदवोचमहं तेभ्यस्तदुत्तम निबोध मे वस्तुनः यद्यनात्वम् आत्मनः प्रश्नयस्तृशः कथं गणितवो विप्रः वक्तुर्वा मे क आशयः पञ्चात्मकेषु भूतेषु समानेषु च वस्तुतः का भवानिति प्रश्नो आचारम्भो ह्यनर्थकः मनसा वशसा दृष्ट्या गृह्यते अन्यद् अभिन्द्रियैः अहमेव न मत्तः अन्यदिति बुद्ध्यत्वम् अंजसा गुणेषु आविशते चेदो गुणश्चेदसि च प्रजाः देवस्य देह उभयं गुणश्चेदो मदात्मनः गुणेषु चाविशन् चित्तम् अभीक्ष्णं गुणस्य वह्यः गुणश्च चित्तप्रभवः मत्रूप उभयं त्यजेत् जागृत स्वप्नसशब्दं च गुणतः बुद्धिवृत्तयः दासं विलक्षणो जीवः साक्षित्वेन विनिश्चितः यर्हि संस्कृति बन्तो अयमात्मनो गुणवृत्तितः मयि दुर्जस्थितः दह्यात् त्यागस्तत् गुणचेतसाम् अहङ्कारकृतं बन्धम् आत्मनः अर्थविपर्ययं वेत्ता निर्वेत्य संसारचिन्तां दुर्जः स्थितस्त्यजेत् यावन्नाणात्तदीः पुंसः न निवर्तेद युक्तिभिः जागत्यपि स्वमन्यज्ञ स्वप्ने जागरणं यथा असत्पादात्मनः अन्येषामभावानां तत्कृतामिदा कदयो एतपश्चास्य मृषः स्वप्नदृशो यथा यो जागरे बहिरणुक्षणधर्मिणो अर्थान् युङ्क्ते समस्तकरणे हृदि तत्सदृक्षान् स्वप्ने सशुद्ध उपसंहृते स एकः श्रुत्यान्वयात्री गुणवृत्तित्रिकेन्द्रियेशः एवं दृश्य गुणदोः मनसस्त्रयवस्था मन्मायया मयि कृतः इति निश्चितार्थाः सञ्चित्यार्थम् अनुमान सदुक्तिदीक्ष्ण ज्ञानासिन भजत मागिल संशयादिं ईक्षते विप्रमम् इदं मनसो विलासं दष्टं विनष्टम् अधिलोलम् अडातचक्रं विज्ञानमेकपुरुदेव विवादि माया स्वप्नस्त्रितां गुणविसर्गकृतो विकल्पः दृष्टिं ततः तदिनिवृत्य निवृत्तदृष्णस्तूष्णीं भवन्निजसुखानुभवो निरीहिका सन्तस्यते अथ यदिदम् अवस्तुबुद्ध्या त्यक्तं प्रमाय न भवेत् स्मृतिराणिपादात् देहं च नस्वरम् अवस्थितमुत्थितं वः चित्तो न पश्यति यदो अत्यकमत्यस्वरूपं दैवादुभेदमुददैव वसादुभेदं वासो यदा परिकृतम् अधिरामदान्तः देहोऽभिदैव वशकः खलु कर्म यावत् स्वारङ्गमं प्रति समीक्षित एव सासुः तं स प्रपञ्चम् अधिरूढसमाधियोगः
स्वप्नं पुनर्न भजते प्रतिपुत्तवस्तुः मयि तत्तुक्तं वो गुह्यं यत् साङ्ख्ययोगयोः जानितमा आहदम यज्ञम यस्मत् धर्मविवक्षया अहं योगस्य साङ्ख्यस्य सत्यस्य अर्थस्य तेजसः परायणं च षष्ठः श्रियकीर्तिर्तमस्य च मां भजन्ति गुणः सर्वे निर्गुणं निरपेक्षकं सुहृदं प्रियमात्मानं साम्यसङ्गातयो अगुणः यदि मे छिन्न सन्देहो मुनयः सनकातयः सभाजयित्वा परयः भक्त्या गृणता संस्तभिः तैरहं भोजितः सम्यक् संस्तुतः परमशिभिः प्रत्ययाय स्वगं धाम पश्यत परमेष्ठिनः प्रत्ययाय स्वगं धाम पश्यतः परमेष्ठिनः इति श्रीमद्बाहुति महापुराणे पारमहंस्यां संहितायां दैरहं भोजितः सम्यक् संस्तुतः परमशिभिः प्रत्ययाय स्वगं धाम पश्यतः परमेष्ठिनः इति श्रीमद्बाहुति महापुराणे पारमहंस्यां संहितायां एकादशस्कन्धे त्रयोदशाध्यायः अथ चतुर्दशाध्यायः उतोवाच वदन्ति कृष्ण श्रेयांसे बहूनि ब्रह्मवादिनः तेषां विकल्पपादाञ्जाम् उदाहो एकमुद्यता श्रीहरे नमः श्री नमः श्री नमः गोपिका जीवनस्मरण गोविंद गोविंद जय जनिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय षष्ठी प्रजाप्य परिपालयन्तां न्यायेन मार्गेण महिमहिषः गोब्राह्मणोऽपि सोमस्ते नित्यं लोकाः समस्ताः सुखिनः भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यत् सकलं परस्मै नारायणाय इति समर्पयामि सर्वं श्रीकृष्णार्पणमस्तु सर्वं श्रीरामार्पणमस्तु राम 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 இதோட பூர்த்தி பண்ணிப்போம் ராம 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 இதோட 7வது நாள் பாராயணம் பூர்த்தி அடையுது அடுத்தது 8வது நாள் பாராயணம் நாளைக்கு அப்புறம் பார்க்கலாம் ராம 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 ராம